ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्चैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरप्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठिते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुशः सुखम् इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञा वायुर्नावमिवाम्बसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापप्रविशन्ति यद्वत् तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति येषा ब्राह्मी स्थितः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ओम इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। Nandalala. We completed the second chapter of Sankhya Yoga. Now they will start about Karma Yoga. Now they allow while writing exam to use books. I thought I may miss the points, so I'll try to use the reference book given by Miyaka so that I don't miss important points. He ended in the second chapter about steadfastness, how to live in equilibrium. It is possible only if you apply your intellect. By applying your intellect, you are able to understand how the senses are drawn into unnecessary activities. Therefore, if you are able to apply your intellect, you will be able to draw your senses in and you will not engage in those actions. Therefore, intellect is superior to action. This is how he ends. Then he says, further how intellect gets spoiled. When we think of something, we get attached to it. Once you get attachment, you get bondage. And you are not able to get what you like, you get into a state of anger. When you get into a state of anger, you lose your balance, you are in delusion, your senses are going astray, and you will lose your memory. Because intellect is spoiled, you get destroyed. Therefore, staying in intellect is superior than action. So this is the Sankhya Yoga. Then Arjuna asks, you say apply your mind, apply your intellect, understand how the minds are being distracted. Therefore stay in mind. You will find peace. Now you say you also act. Why are you contradicting yourself? Why don't you clarify to me? You are not contradicting, I am unable to understand. I submit to you, please give me a lot more clarity. What he says is that by avoiding work, nobody gets salvation. By doing work, people get salvation. There is a person who can find action in inaction, can find inaction in action. It all depends on how do you act. Now, I have nothing to achieve in this world. I am in action all the time. I know my previous avatar, I know my next avatar. You don't know any of them. But you will be born, but you will not know what was your past.
You will not know what is going to be your future, but the present is what you are. You neither know the date of your birth, you don't date of your expiry, but you have got a life to live between birth and death. Why do you want to live qualitatively? This is how you have to apply your intellect and get your mind to work. If you take the life of Lord Krishna, he was born in a jail. Immediately he has to ensure that the jail gates are opened. He is carried across the river in rain. He goes there, he plays there, he fights there, he kills everybody, comes back, kills his own uncle. Then he decides to leave Mathura and wants to go to Dwaraka so that he didn't want the Yadavas to be killed by the Kamsa clan. And he was ruling like a king. He acted, and last moment when he wanted not to act, he just went to forest. He was killed by an hunter. So from cradle to so-called grave, he was always active. In fact, this is one of the reasons Akka built Nandalala temple. Because there was a debate, why should Akka build a temple for Lord Krishna? Why not for Jambageshwara? Why not for herself, Sri Sagalandeswari? Why choose Krishna? This is one of satsangs which happened way back in 90s at Akka's house. Every Monday used to have one, every first Monday of a month. When this was analyzed, she asked me this question, why did they build Lord Krishna? Do you have any answer? What happened to me was, just like Krishna, we were always active. She said, it is not that I want to be active. I want to be active, therefore you follow, you act. I don't want you to be a somberi, a lazy person. A lazy person cannot obtain mukti. Even a lazy person has to do something to keep the life within this body. Therefore, nobody can escape action. Therefore, please engage in action. And he says that yajna we do is what we do for invoking the blessings of God. They give rain. Because they give rain, we get what you call rice, wheat, everything. Therefore, we are able to get. But what you do as a human being? If you cook food for yourself, it is adama. If you cook for others, that is uttama. He classifies into three. He says here also, he says in another chapter also the same thing in an indirect way. What is a great act? A person cooks food for other people and makes them eat first. That is a great act. A person cooks food, eats himself, and gives the balance to somebody else. That is a middle act. The worst act is a person who cooks for himself and eats and doesn't give to anybody, he rather throw food rather than giving it to somebody. Now you understand the purpose of your action. Therefore, inaction is not an option. Action is the only option. When I am acting, what do you want? You should not act. Then Arjuna once again asked, now I understand I have to act. But what makes me get distracted? Krishna says that the only thing that gets you distracted is your anger, your jealousy, and your attachment. If you are able to act beyond this, act an instrument of me, that is the best form of yoga you can do, you can attain me. You don't have to stay in a state of intellect, enjoying your Atma, but being lazy. I would rather prefer that you act, but you act, dedicate the action to me. The fruits of action we'll cover later in another chapter. Here he says, dedicate the action itself to me, and that is the best part of Karma Yoga. Then he's going to confuse us in the next chapter with Jnana Yoga. Let us go for it. Om Shri Paramatmane Namaha Atha Tritiyoऽध्यायः Karma Yogaः Arjuna Uvacha Jyayasi Chet Karmanaste Madha Buddhir Janardana Tatyam Karmani Ghore Mam Niyojayasi Keshava Vyamishreneva Vakyena Buddhim Mohayasiva Me Tadekam Vada Nischitya Yena Shreyohamapnuyam Shri Bhagavan Uvacha Lokesmin Vividhanishta Pura Prokta Mayanagha Jnana Yogena Sankyanam Karma Yogena Yoginam Na Karmanam Manarambhan Naishkarmyam Purushoshtate
सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठन्त्यकर्मकृते कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थात्मूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्मज्यायोच्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्कल्पमाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोऽस्त्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायेभ्यो यो भुङ्क्ते स्वेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुज्यते ते दुःखं पापो ये च पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो भोगं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतानार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धि आस्थितो जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यद्याचरति श्रेष्ठः तत्तदेवेतरो जनः यथा यत्प्रमाणं कुरुते लोकस्तदनुवर्तते अते पार्थानि कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः अत्सदीयौ उत्सीदेयुर्मे लोका न कुर्यात् कर्म चेदहं सङ्करस्य च कर्तास्य उपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांसदा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सञ्जन्ते गुणकर्मसु तान कृत्स्नविदो वृन्दान् कृत्स्नविद् न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः एते मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्ते मुच्यन्ते नोऽपि कर्मभिः ते ये त्वेतदभ्यसूयन्ते नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवश्यमागच्छेत् तौ ह्यस्य प्रतिपन्थिनौ श्रेयान् स्वधर्मो निगुणः परधर्मान् स्वनुष्ठितान् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः
महाशनो महापाप्मा पुजध्येन मिहवैरिणम् धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेन तमावृतम् आवृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनां तस्मादिन्द्रियमान्यादौ नियम्य भरतर्षभ पाप्मानं प्रदहिप्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जगिशत्रुं महाबाहो कामरूपं दुरासतम् ओम तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः श्रीकृष्णार्पणमस्तु। From Karma Yoga, Lord Krishna transit into Jnana Karma Sannyasa Yoga. One of the important messages of the earlier chapter, Karma Yoga, was what Akka said, why I am in action, because all of you see me. Therefore, I want to stand as an example. Even the last words were, please stay united, please engage in Manishya Sarva, please say, I don't want anybody, I don't distract. These are the last words she said in the last days. That means she was trying to counsel us even at the last moment when she wanted to give up her body. Now what 3.21 of Karma Yoga, that chapter 3 says is that whatever a great man does, others follow. Whatever he justifies, others tend to justify. Now the great man confuses himself. If I'm a politician or if I'm a leader, I want people to follow me. But I'm not a leader who has applied my intellect to get over mind and then act in a good fashion. I'm a wrong leader. I create wrong followers. As people run our families or as leaders will run our offices, this is the message Akka says. People are going to observe you. You happen to be their leader on paper or in position. You tend to follow that because you want to please him, you want to imitate him, you want to go through him. Therefore, please follow the path I laid down to you. Now, what is the path which is very clearly explained in Jnana Karma Yoga by Lord Krishna? Arjuna, I understand from your facial expression that you are still confused. You think that I am trying to force you into a war and trying to give you some kind of preaching which does not appeal to you, which does not motivate you to get into action. I am trying to tell you about what is action, why should you engage in action, and how do you find action in inaction. This is not something I am telling you now. This I told way back to Lord Surya. This is 27th time I am coming to this word and tell you. So this teaching is older than me itself. This is older than Veda itself. Vedas only enunciated this teaching. This I am giving it to you. I never gave this to you. I have taken several avatars. You have taken in several births. You don't know who you were in the previous birth. You will not know who you are going to be in the next birth. I know both. That is the difference between you and me. Why do I come here? Avitranaya sadhunam. That is given in this chapter only. Whenever he will try to overtake dharma, I come down and protect dharma by killing evil. This is my divinity. Therefore, how do you reach me? When you do engage in action, don't expect anything out of that action. Accept what comes out as a prasada of me. Dedicate your action to me. Then you are free from that action.
you have reached the stage of a pure intellect, you have also reached the stage of a sannyasi. See, this is where what I want to say is that you will be very busy, but people will not see you are busy. You will not be busy, but very active. This is what Akka used to say. The dog keeps going here and there. A monkey keeps jumping here and there, but they don't have a destination. நாய்க்கு நேரம் இல்லை, ஆனால் என்ன வேலைன்னு தெரியாது. வேலையில்லை, ஆனால் எனக்கு நேரம் இல்லை. I don't know how to stand still, but I keep active. I don't know why I'm active. Because you are confused. Because in every action you want something in expectation. If you are able to give that expectation and dedicate the work to me, you can achieve this one. And it talks about people who do several things to get jnana. People do in pranayama, and he talks about yajna. People performing yajna like that. What he says, the best yajna is to do the duty that is prescribed for you. You don't try to do some other person's duty. The duty of these purohits is to get us the yajna done. I can't go and do it. At the best I can do it, arrange for this, try to respect them, try to give them the right kind of reward, and try to feed every people. That is what I am expected to do. When they do this yajna properly, they are sannyasis. They get salvation. When I arrange everything perfectly and try to feed everybody who comes here, I am also a sannyasi. I don't expect punya out of it. I don't expect recognition out of it. Therefore, that is the best penance one can do. What you are now is got in doubt. There is no future for anybody who lives in doubt. If you are always in doubt, you have no future. How to get out of the doubt? That is with you. Here he says that, please ask yourself who you are. Arjuna keeps on saying, tell me what is good, what is bad. He says, you understand what is good, what bad. You apply your mind. You are not this body. First you get that feeling. Therefore you feel you are immortal. Then if you are immortal, why should I get another body? That depends on how do you act. Therefore, once you get this knowledge is the sword that will kill all your doubts. Therefore, dispelling your doubt is within yourself. Engage in the query, who am I? And what I am doing in this action, or I am losing by not being active. We'll get into the next chapter. ॐ श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मुनिरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः
ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्मणि लिप्यन्ति न मे कर्मफले स्पृहा इति मां योऽपि जानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यापि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नमकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धाविसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवानस्ति तेजसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वान्द्रियकर्माणि प्राणमकर्मणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञ योगयज्ञस्तथापरे स्वाध्याययज्ञाश्च यतयः संसितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथापरे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा राज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्दितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमसा यज्ञान् ज्ञानयज्ञः परन्तपः सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यति पाण्डवः येन भूतान्यशेषेण द्रक्ष्यस्यात्मन योमुनि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यति यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशां पवित्रमिह विद्यते यस्त्वयं योगसंसिद्धः कालनेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिः अचिरायणाधिगच्छति अश्रदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्यन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृस्थं ज्ञानसिनात्मनः चित्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
what you do with your mind is sannyasa. How does he explain that? For doing it, he was kind enough to take me up to the Kekinigar bus stand. His tire became flat. It was midnight and it was about to rain, and Lalita was pregnant carrying Saujanya in her womb. Then I had a friend coming in the cycle. He said, "Sir, can you come in? Double got only one small briefcase." He says, "Doubles." He dropped me off 200 meters and said, "Okay, reach Ajanta Tailors, you can walk from here," and he went away. I walked the last 200 meters and reached home. Lalita was safe. My father was suffering from stroke. He was also safe. I felt very nice. Next day I explained to Akka, this is what happened. Akka asked me, "Do you lose the pleasure of traveling in?" No, no. What did you feel at the end of the day? My God, Akka helped me to reach home. So reaching home was your goal. You had several methods of getting it, but since it did not get attached to it, this is called true sannyasa. Now, I don't think anybody can explain sannyasa in such a way. So she said, sannyasa is in part of mind. As long as you don't feel attached to it or long for that pleasure, you are a sannyasi. I don't know whether a sannyasi or not, but at least one thing I learned was this. One more example, because I explained this, I'll have to give that example. It says that you don't get attached to fruits of action, don't have any expectation. The simple way to understand this, what I heard from Swami Dayananda Saraswati. I'm staying in near IIM Bangalore. I want to go to Malaysia. I'm on the opposite side of the bus stand. There is about 100 meters to cross to go to the bus stand. There are 4 possibilities. I cross the road. I get the bus at the right time. I reach Malaysia on time. One possibility. I cross the road. Bus comes late. I am unable to reach Malaysia on time. Another possibilities. I cross the road. Prasanna comes in his car and I drop you in Malaysia. That is also possible. So you get what you expected. You get what is less than expected. You get something get more than expected. There is one more possibility. You are in a hurry. You want to somehow reach the other side of the bus stand. You don't look left and right. You just bulge into the road. You land in the hospital. The hospital just there. Fortis hospital is there. So your choice is first is to cross the road properly. Look at right. Look at left, and move. Balance is with God's. Prasanna can come and take me. Bus can come on time. Bus cannot come on time. What is in your hand is this one. Don't get attached to the expectation. Just do your work at this point in time. Then you are a true sannyasi. It is not difficult to understand what is sannyasa. Then what Krishna says is, this is possible at this state if you understand what is the soul. If you understand that the soul is immortal, soul has no sin or punya, soul does not ask you to do this and that. What asks you to do this and that is your mind and desire and your attachments, what you want to do. Therefore, Atma is so pure. That is Atma in you. That is the same Atma in whatever you see. I am that Atma. If you are able to understand this at least intellectually, and slowly we will be in a position to achieve that stage. You have achieved the stage of yoga, but you have to keep engaged in action. You cannot sacrifice action. Then how do you get and feel Atma? He says, sit, focus on your tip of the nose, observe your breath, and try to find me there. He explains this Dhyana Yoga in the subsequent chapter, 60th chapter. ॐ श्रीपरमात्मने नमः। अथ पञ्चमोऽध्यायः सन्न्यासयोगः।
अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेयजेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा अचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्पशन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैवं सुकृतं विभुः अज्ञानानावृतं ज्ञानं येन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्ध्यस्तत्तदात्मनः तन्निष्ठस्तत्परायणः तद्बुद्ध्यस्तदात्मानः तन्निष्ठस्तत्परायणः गच्छन्त्युपनावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पण्डिताः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येयं प्राप्य नोद्वेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वशक्तात्मा विन्दन्त्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षय्यमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधाद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः रामः तथान्तर्ज्योतिरेव च स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यश्च चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा युक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः कृष्णार्पणमस्तु। And next is Dhyana Yogam. It is one of the shortest chapters in
Bhagavat Gita. He talked about trying to focus on your forehead and trying to feel your Atma. What is he continue to do that? He'll be able to somewhat realize that the Atma in you is me and same Atma is everywhere. Once you get this equilibrium, you can take in ice water, cold bath, that won't affect you. You can take in hot water, it won't affect you. You will stand in equilibrium. And you become a yogi at this point in time. Arjuna asks him, you say it is possible to do this yoga by controlling your mind, controlling your senses. But mind is so wavering, it is impossible to control. I am not a tortoise to control like that. What do you do? If I start doing it, if I fail, what happens to me? Krishna says, you ask the right question, there is no harm in it. You start trying to meditate on me and try to see that I am everything, you will slip. It doesn't matter. Since you started practicing it, your next birth will be far superior. There you will pursue the same kind of dhyana. After some time, you will reach the state of salvation. You will have no birth or death. In this case, even 1 minute of meditation by you on a day is good enough. I will take care of you, because that 1 minute of meditation is what I want from you, that I am everything. But your worldly things will make you deviate from that. But if you are able to do 1 minute one day, 2 minutes next day, you can be assured that I will take care of you in your future births and take you upper and take you to the right place. That is my abode. ॐ श्री परमात्मने नमः। अथ षष्ठोऽध्यायः ध्यानयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलम् कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न हि असन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षेर्मुनेर्योगम् कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् आत्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मानमनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो जितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युज्येत सततम् आत्मानं रकसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं शैलाजनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युज्यन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थानमधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चापि स्वप्नशीलस्य जागृतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखगा यदा विनयितं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्कते सोमपास्मृता योगिनो यतचित्तस्य
युञ्जतो योगमात्मनः यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र च दैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग योगं योगसञ्चितं स निश्चयेन युक्तोक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनयम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्याधृतगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्तथोऽन्यं यैतद् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युज्यन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि न च मेनेन प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपन्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितं स्थिरां चञ्चलं हि मनः कृष्टा प्रमाति बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं जलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पार्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नाद्यतमानस्तु योगेशं शुद्धकिल्बिषः अनेकजन्मसंसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ध्यानयोगो नाम षष्ठोऽध्यायः श्रीकृष्णार्पणमस्तु। We'll now cover both chapters, 7 and 8, they are interconnected. The 7th chapter is Jnana Vijnana Yogam. The 8th chapter is Akshara Brahma Yogam. Lord Krishna says, you surrender unto me, you can see everything in me. People really do not know who am I. I created this
5 elements. I created the buddhi, ahankara, everything. There are 8 things. All are created by me. They are in me. I am not in them. They are in me, but I am not in them. There are people who worship me out of fear. I remove their fear. There are people who worship me for some gains. I give them the gains. There are some people who worship lesser gods. It is me who gives the benefit of praying those gods. They are in between me and them, but I am giving everything. There are people think of me for the sake of me. They would devotion to me, only seeking me, not getting out of fear or getting out of poverty or something. The person who loves me for the sake of me, he is very dear to me. I actually love him. There are 3 gunas which are created by me, but I am not in all of them. That is a maya. If you meditate on me, you can cross it and reach that place. And there are times which are apt for a person to die. When he dies thinking of me, he is never reborn. A person who leaves this body during Uttarayanam, during daytime, he gives where all the places when a person can leave this body so that he reaches me. That is possible only if you are meditating on me. That is how Bhishma was able to extend his life up to Uttarayanam so that he can do it. Because he was thinking of Krishna all the time, though he was fighting on the wrong side. So these 2 are little intricate chapters that may not appeal to every common man because nobody wants to do the time of death, then they get into confusion. But understand that if you are in a position to remember Krishna all the time, it is possible you will be able to get your departure from this body at the time where he specifies that is good for you. We'll do these 2 chapters, we'll come back for the 10th chapter, 9th and 10th chapter. Om Shri Paramatmane Namaha. Atha Saptamoadhyayah Jnana Vijnana Yogaha. Shri Bhagavanuvacha Maya Saktamana Partha Yogam Yunjanmadashrayah Asamshayam Samagrambam Yatha Jnasati Dashrano Jnanam Teham Savijnanam Idam Bhakshyam Yasheshadah Yajñātvā neha bhūyo Jnātavyam avasishyate Manushyanam Sahasreshu Kaschidyatyati Vidyate Yatatāmapi Siddhānam Kaschinmāṁ Veti Tattvataha Bhūmirāpo nalo Vāyuho Khammano Buddhireva ca Ahankara Gitiyam me Bhinnā Prakritirashtadha Apareyamiti Svanyām Prakritim Viddhi me Parām Jiva Bhūtām Mahābāho Yedam Dhargyate Jagate Etadhyonini Bhūtāni Sarvāni Tyupadhāraya Aham Krishnasya Jagataha Prabhavah Pralayasthatha Mattah Paradaram Nānyate Kichidasti Dhananjaya Magi Sarvamidam Protam Sutre Maniganāyiva Rasoham Apsukaunteya Prabhasmi Rashishuryayoh Pranavak Sarvadedeshu Shabdakke Paurusham Nusho Punya Gantah Prativyam ca Tejaschasmi Vibhavasau Jivanam Sarvabhuteshu Tapaschasmi Tapaspishu Bijam Mam Sarvabhutanam Viddipartha Sanatana Buddhir Buddhimatamasmi Tejas Tejasvinamaham Balam Balavatamasmi Kamamagavivarjitam Dharma Viruddho Bhuteshu Kamosmi Bharatarishava Echaiva Sattika Bhava Rajasastamasaschaye Mattaye Veititan Vidhi Tattvahaktešu Bemayi Tribhirgunamayir Bhavaihi Yebis Sarvamidam Jagate Mohitam Nabhijanati Mamebhyah Paramavyayam Devi Hyesha Gunamayi Mama Maya Duratyaya Mameva Ye Prapadyante Maya Medam Tarantite Namam Dushkritino Mudha Prapadyante Naradhamaha Maya Yapahata Jnana Asuram Bhavamashita Chaturvidha Bhajante Mam Jana Sukritino Arjuna Harto Jignasurartarti Jnani Chabaratarishabha Tesham Jnani Nityayukta Sheva Bhakti Shishyate Priyo Hinyani Notyartam Aham Sacha Mama Priyaha Udara Sarvaye Vaite Jnani Tvatmaiva Me Madam Astita Sahi Yuktatma Mamevanuptamam Uttamam Gatim Bahunam Janmanam Ante Jnanavan Mam Prapadyate Vasudeva Sarvamidhi Samahatma Sudurlabha
कामस्तैस्तैर्कृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियतमास्थाय प्रकृत्यान्यता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विवधाम्यहम् सदतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्यम् अनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषः समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वत्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यदन्ति ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतमादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः श्रीकृष्णार्पणमस्तु ॐ परमात्मने नमः अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि यथात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमम् स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजन्ते कलेवरं तं तमेवैति कौन्तेय तदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामेवैष्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयान् समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं परुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशान्ति यद्यातयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृति निरुध्य च मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यशेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं योः तेहो रात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते
रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे परस्तस्मात्तु भावोऽन्यो अव्यक्तो व्यक्तमात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु स न विनश्यति अव्यक्तोऽक्षरयुक्त्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तदा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रसमं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णो गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अनन्या वर्तते पुनः नैसे सृतिपार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठितम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः श्रीकृष्णार्पणमस्तु। We will now take the shot at the most important chapter, which is supposed to be very secret, Raja Vidya Raja Yoham. We will take together chapter 10 also, because that is complete by reading 9 and 10. Then we walk into Visuri of Uttanisam, that is 11th chapter. If you split it, you won't get that answer. Arjuna is free from jealousy. Therefore, we are entitled to know this Ragasya, which I am telling you only. I created this entire world, but all the worlds are in me. He once again repeats, I am not in any of them. If you ask me how I am transcending everything, I am mother, I am father, I am grandfather, I am the foundation for everything. I am the four Vedas, I am Omkara, I am the witness. If one understands this, he attains me. Here, the 9.21 and 9.22, which are very important to understand. I asked you to surrender unto me and reveal to you I am the creator, but I am not in the creation, but all creations are in me. If you surrender unto me, I take care of all your needs. I not only grant all these that are good for you, I also sustain them. Yoga Chemam Mahamyakam. If a person merges into me like water into milk, he becomes one of me. I decide the good and bad for him based on his actions, because there are times when he can deviate from me, engage in actions, those actions bind him. I decide the benefit or otherwise of those actions. If the benefit is good, I give it in full. If it is not so beneficial, I try to reduce the evil benefit. I told that there are 4 types of people who worship me. There are people who don't worship me at all. I don't bother about them. But the day they start worshipping me, I take care of them. That's one of the reasons I do give boons to even Rakshasas. Then he goes to describe who is he in full. This is very long. I'll try to make it as short as possible. In Vedas, I am Shama Veda. In Indras, I am Devendra. In senses, I am the mind. I am the emotion. In several Rudras, I am Shankara. In all the Rakshasas, I am Kubera. I am fire. I am the greatest of mountains, Himalayas.
I am the Brihaspati, the guru of Devas. In Senadhipatis, I am Skanda. In water, I am ocean. In rivers, I am Ganga. In rishis, I am Bhrigu. I am the Pranava. I am the Japa. I am the last to achieve. I am the Astabhriksha. I am the Narada. I am Chitrada. I am Kapila Muni. I am Uchaisrava. I am Airavata. I am the fragrance in flowers. I am the coolness in water. If you take any item, there is a character to that item. If you remove that character, that item is not known. I am that character. Therefore, whatever we see, if you smell jasmine, the smell is Lord Krishna. Without him, it won't smell. In the best of everything, he is the best. He describes in such a way, Arjuna longs to see him. You have got just two hands. He says, people think I am an ordinary human being. This is the Maya. I am the person who created all of you. I took this avatar to elevate all of you. But you tried to get me to your level and try to treat me as another human being. I accept it. I accept that role as another human being, but I want to be a guru and tell who am I to you so that you are guided on the right path. Then he shows his Vishnurupa. He will show you the next chapter. श्री परमात्मने नमः। नवमोऽध्यायः राजविद्या राजगुह्ययोगः। उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते वृत्तिसंसारवर्त्मनि। मया तदमिदं सर्वं जगदव्यक्तमूर्तिना वत्स्यानि सर्वभूतानि न चाहं तेष्वस्थितः न च वत्स्यानि भूतानि। पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानि उपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पवृक्षे पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वमवष्टम्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रुताः। महात्मनस्तु मां प्रार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतश्च विरवृताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ते यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञः स्वादहं महमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरगम्भुतं। पितामहस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋत्साम यजुरेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्यमां सोमपाः पूतपापा यज्ञैरविष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अष्टन्ति दिव्यान् दिवि देवभोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रयी धर्ममनुप्रताप्
कथागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यबृन्दन्नधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्तेनातश्च वन्दिते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्य यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपकृतम् अश्नामि प्रियतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तथासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् दुराचारो भजन्ते मामनन्यभाग् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीह न मे भक्ति प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यमन् इमं प्राप्य भजस्व मां मन्मना भवद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि यत्यत्वम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यो नाम नवमोऽध्यायः श्रीकृष्णार्पणमस्तु ॐ श्रीमात्मने नमः अथ दशमोऽध्यायः भूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिच्च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः समः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा ममता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तदा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यतेनात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषाम् एवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रवीशिते सर्वमेतद्वृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिर्भिर्लोकान् इमां स्त्वं व्याप्य तिष्ठति कथं विद्यामहं योगिं
त्वां तदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवान् मया विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्तथे कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूतशयास्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषामविदंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानां च चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोदशां च मुख्यं मां विद्धि वार्तबृहस्पतिं सेनानीनामहं स्कन्दः सरसामपि सागरः महर्षीणां भृगुरहं गिरामस्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवससमश्वानां विद्धिमां ममृतोद्भवाम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्वः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वारुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं झषाणां मकरश्चास्मि श्रोतवामस्मि शयाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिः श्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनामशुना कविः दण्डो दमयितामस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं इच्छामि सर्वभूतानां बीजं तदहमर्जुन न तदस्मि विना स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तूद्दुदेशसप्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमस्तत्त्वं श्रीमद्भूतितमेव वा तत्तद्देवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन ऋषिभ्याहमिदं कृष्णम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः श्रीकृष्णार्पणमस्तु। We'll take chapter 11 and 12 together. They are interconnected. Lord Krishna shows the Vishwarupa to Arjuna. Then he asks for what is the best. He talks about bhakti, that is devotion. Lord Krishna says that I created this world, I sustain it, the world doesn't sustain it. How do I sustain it? With a minute particle of mine, I am sustained that. Then Arjuna asked me, if that is the minute part, what is the biggest part of you? Can you please show your biggest part? Then Krishna says, you cannot see with your naked eye. I'll have to give you a special eye for you to see me. Then he takes a huge avatar, where Arjuna finds everything that he can see in this world,
with his naked eye. The mountain, rivers, most importantly, the birth and death of people. He has not killed anybody, but he has seen Krishna with his huge jwala, like a kala, swallowing Vishnu, Duryodhana, Karna, even his own children. So Arjuna was given the result of the war much before in hand. So he realizes that he is going to kill only the people who are already killed. Therefore, he says, I'm really frightened. Please come back with your own form, with just 4 hands. That is good enough for me. Krishna takes compassion in him, says, I have not shown this kind of Vishnu Rupam to anybody. You are special to me. You can do yajnas, you can do several things, pujas, but I will not reveal my full form to you. I can reveal to somebody who meditates on me, completely surrendering to me. I will show them my full form in their inner eyes. Then Arjuna asks him, what is best? He says, bhakti is the best. I already told you in the 9th chapter that what is that I need from you? I have everything. I don't need anything. But if you surrender unto me, patram toyam, even if you give me a leaf or a drop of water, I accept it. I accepted you, so complete surrender and treat me as one of you. That is bhakti. A complete surrender and believing in him that he will do everything. That only I am an instant of him, I am not acting on my own. That is surrender. With that bhakti, you can realize me. We will complete this chapter and go to 13, 14, 15. ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्राह्य परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां सुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथात्यत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णकृतानि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश इच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यते द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगमधुस्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च विद्वान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्दरूपं नान्तं न मध्यं न पुनस्त्वदादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वादुर्निरीक्षं समन्तात् दीप्तानलार्कद्वितिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतवर्धमोघा गोप्तासनासनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदन्तपन्तं
द्यावा पृथिव्योदितमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं त्ववेदं लोकत्रयं प्रव्यथितं महात्मन् द्वां सुरङ्गया विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति इत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनौ मरुतश्चोष्ममाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुपत्रनेत्रं महाबाहो बाहूरुपादं बहूदरं बहुदंष्ट्राकराळं दृष्ट्वा लोकाः प्रव्यथितास्तदाहं नवस्पृशं दीप्तमनेकवर्णं व्यात्थानं दीपविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितानन्तरात्मा मृतिं च विन्दामि शवं च विष्णो दंष्ट्राकराळानि च मे मुखानि दृष्टिकालानलसन्निभानि विशोणनलभेन शर्म प्रसीददेवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सकैवावनिपलानुलङ् विनिपालसङ्गैः भीष्मद्रोणः सूतपुत्रस्तथासो सहास्मदीयैरपि सोऽधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकराळानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सदृश्यन्ते शून्यतैरुत्तमाङ्गैः यथा नदीनां भगवोऽम्बुवेगाः समुद्रवेगाभिमुखाद्रवन्ति तथा तवामि नरलोकवीरा विशान्तिवक्त्राण्यभिज्वलन्ति यथा प्रदीपं ज्वलनं पतङ्गा विशन्ति नाशाय समर्थवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समर्थवेगाः लेलिख्यसेऽग्रसमानः समन्तात् लोकान् समग्रान् वदन्नैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्त्ववोग्राः प्रतपन्ति विष्णो आख्याहिमेको भगवानुरूपो नमोऽस्तु ते देववरप्रसीद जिज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृद्धिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत्प्रवृद्धो लोकान् समाहुर्तुमिह प्रवृत्तः युद्धेऽपि तां न भविष्यन्ति सर्वे एव स्थिताः प्राप्त्ययोधाः तस्मात् त्वमुत्तिष्ठ कौशो बलवस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जगिमा योधिष्ठा युधास्त्वजयितास्तिरणे सपत्न्यां सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सद्गतं भीतभीतः प्रणम्य सगद्गतं अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्य जगत्प्रकृष्ट्यनुरज्यसे च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः स्थाने हृषीकेश तव प्रकीर्त्य जगत्प्रकृष्ट्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन स्मरेन्महात्मन् यरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं परं यते त्वामादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणश्च शाङ्कः प्रजापतिस्त्वं प्रतिपा नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादुतपृष्ठदस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोति ततोऽसि सर्वः सखेति मत्वा प्रभुसंभवक्तं हे कृष्ण हे यादव हे सखेति अजानतामहिमानं तदेवं मया प्रमादात् प्रणयेर्वगापि यच्छावहासार्थसमत्कृतोऽसि विहारशय्यासनभोजनेषु एको तवाच्युच्युत सत्समक्षं तक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् तत्त्वसमोत्सत्यभ्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिभप्रभावः तस्मात् प्रणम्य प्रणिधाय गायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सकेशवक्युः पितृप्रियायार्हसि प्रियविसोढुम् अदृष्टपूर्वं ह्यषितोऽस्मि दृष्ट्वा भयेन च प्रव्यतिनं मनो मे तदेत मे दर्शयमेव रूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते
श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोऽयं विश्वमनन्तमाद्यं यन्मे तुदन्येन दृष्टपूर्वं न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृक्ममेदं यो व्यपेतभिः प्रतीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवास्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः प्रकृतं गतः श्रीभगवानुवाच सुदर्शमिदं रूपं दृष्ट्वा नसि यन्मम देवा अप्यस्वरूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यता शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यदा भक्त्या तुनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मन्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम 11 कृष्णार्पणमस्तु। ॐ श्रीपरमात्मने नमः। अथ 12 भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमा। श्रीभगवानुवाच मय्यावेश्यमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलध्रुवम् नियेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहितेरताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्व मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि निचिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निविनशिष्यन्ति मय्येव अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो माम् इच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुम् उद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः। हर्षमर्षभयोद्वेगौ मुक्तौ यः स च मे प्रियः अनपेक्षशुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमाः भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 कृष्णार्पणमस्तु।
If you have the time, I have the inclination. Because the next 4-5 chapters are very involving. It is not within my comprehension to explain it in full, but I can give traces of it. They are going to do Sandhya. That gives me some time to not to rush through, but try to go one by one. We'll try to cover from 13 to 17 now. The 13th is Kshetrajna Vibhaga Yogam. You must understand the body, understand what is the gross elements of the body, what are the subtle elements of the body, which makes this body act, which makes this body act as an instrument of its ego, which makes its body act as an instrument of God. What is all comprehensive? We understand our body, we understand our organs, we can see, we can hear, we can act, we can walk. But why do we use this body? How do we use this body? Then that comes the mind. So we see many things, we get impressions. Those impressions are stored in us. We try to use these impressions to make judgments and try to act. When we try to act, how do we act? Do we act out of impulse, or do we act out of applying our intellect? So we understand our organs. We understand the organs do perform something. Do they perform something consciously or unconsciously? There are things which do unconsciously. Sometimes fail is spit unconsciously also. But what Krishna says is understand your body first, how it is motivated. A dog can bite, can shout and go away. It acts out of fear or fright. It has no mind. It has just got impulse, a self-preservation instinct to survive. But human is the only species which has been given this mind. So how do we use this mind? Therefore, we should be able to understand that there is something in us beyond our sense organs which makes our mind decide something, act upon it. Therefore, we get to the sixth stage of our discriminative power that is also within us. How do I use my discriminative power? Do I use it because of my ego? Or I use it because of a sense of compassion? This body acts because there is life in it. Who provides this life? I don't provide this life. Somebody provides this life, which is God. Where does God live? He is within you. You are not able to understand that. So there is one type of Atma which gets attached to all our desires and makes our intellect act upon it. There is another part of our Atma which is a witness to all of these things. It may look a little complicated. It is being observer and being observed. To make it very simple, when I say I am, who are you? I can say I am Shankaran. Who are you? I am a director of a company. Remove these shields. Who are you? I am a person who has passed some examinations. I am knowledgeable. Who are you? I am a man. Who are you? I got a body. Then who are you? This is my eye, this is my this one. Then who are you? I am not any of things. If I am not this body, I am not this intellect, I am somebody else. That who is that I am? You keep searching for that. That is the ability to differentiate between Kshetrajna and Kshetrajna. The body is the Kshetra. Who makes it act? Is Kshetrajna
and who observes is Paramatma. This is the whole concept. Now, a person who understands this has to understand how they are activated. These are activated by three types of gunas. In our satsangs, we talked about it, Sattva-guna, Rajoguna, Tamoguna. It's very simple to understand this. Sattva-guna is one who doesn't talk much. He loves to be at peace. He doesn't distinguish between people. He treats everybody as a embodiment of God. He speaks softly, he walks softly, and he thinks before he acts. A Rajoguna person is a lot more emotional. He is very attached. He is attached to ego. It doesn't perform as an impulse, but performs as an instrument of his ego. I am the doer, I am the doer, I am the doer. Now, there is other person, Tamoguna, who does not know what is good at all. He is the laziest person in the world. He loves to drink, be merry, not to do anything, try to harm people. He can describe several things with these three gunas because this is all covered in the 4 chapters. A simple thing is like, for example, I want to give money, correct? I give money without any expectation, even recognition, the person who needs it before he asks for it. That's it, Sattva-guna. I give money because somebody asked me. If I give it to him, I think I can get some benefit. There is a quid pro quo, that is Rajoguna. Tamoguna is that a person comes and asks you something, you rob something from him. So if it can be as simple as that is what it is. Similarly, if I cook and eat for myself and don't give to anybody, that is Tamoguna. I cook, eat and serve somebody, that is Rajoguna. I cook, offer to somebody I need, that is Tamoguna. I do yajna to get powers so that I can become a great asura, Tamoguna. I get boons so that I can help somebody, that is Rajoguna. I don't want any of these powers. Because power gives me ego. I want to be part of you. As long as I live in this world, I want to be an instrument of you. This is Sattva Guna. God created these gunas. He has given us the mind and intellect to choose the guna which we want to follow. So that choice is given to us. That choice is not given to a dog or a lion. They have got only flight or fright. We have flight, we have fright, we have act, we can defend, we can do everything. We can harm ourselves, we can harm somebody else also. Similarly, we observe penance. Somebody doesn't want to eat, just becomes like a leaf. That is also called tamoguna. I meditate, I pray, satvically, I get some pain, I share this. That is a penance of rajoguna. I don't do any of these things. I think of God, I want to merge with Him. I don't want any of these activities. That is sattva guna. But these three gunas are mayas. These mayas are created by Lord Krishna. He is beyond that. So a person who is able to transcend and understand these gunas and who stays away these gunas, he is a realized soul. When the life leaves his body, he is not born once again. So this is the short form of explanation of these 3-4 chapters. He also says that how do you choose your guna also depends on how do you choose your food. If you want to say in sattva guna, you have to take simple rule, I eat to live, I don't live to eat. Simple. I eat couple of idlis, one lunch, one dinner, good for me. That is gives you sattva guna. Milk, juicy fruits, ghee, slightly sweet or extremely salt. Rajaguna is that we want spice in everything. We want to eat meat, we want to eat everything. That
actually makes your senses go after various distractions. That is Rajoguna. Sattva is intoxication. Just a person wants to live through drugs. Tamoguna. That is Tamoguna, sorry. So if you choose your food, you can choose your behavior. If you choose your behavior, you choose your guna. If you choose your guna, you can be Sattva Guna. Unless you eat Sattva Guna, we are not able to transcend the three gunas and be part of it. Now, having said all these things, it is difficult for us to practice this. As an ordinary man, I am a mixer of something. None of us are purely sattvic, none of us are purely rajasic. We choose this as the occasion demands, either consciously or unconsciously. When you do it consciously, apply your intellect, you are unlikely to err. When you do it because somebody else does this, I compare himself with him, that causes Rajoguna. Therefore, what Krishna says right from the beginning is that I have given that the discriminating power to you, your mind to you, you should be able to choose the guna, your choice. Anger is a bad thing, but using anger as an instrument is not bad. A mother tries to be angry with the child, she is not really angry. She acts as she is angry, a true mother I am talking about. And, therefore, that if you are able to do that, you are choosing tool as an anger, not to reflect your ego, but to correct the other person. So if you are able to apply your mind to say, why I am choosing this particular thought? Am I doing it out of ego or helplessness, or am I doing it of a choice? So some of these things is like, for example, do you want to think after you have spoken your words, or you want to think before you use your words? Lord Rama says that, given by Akka in this one. I can take back the arrow which I have released from my bow. I cannot take back the words I have given. I gave word to Sugriva, I will give him kingdom. If I win Sri Lanka, I will give it to him. If I am unable to win Sri Lanka, still he has surrendered to me, I will give Ayodhya to him. I will request my Bharata to say, please sacrifice this. Don't ask me to be there. I will give it to Sugriva. So that is the kind. I have given a word that he will be a king. I have to do that. So I have given a word that I will protect the rishis. Therefore, I have to engage in this war. So he thinks before he gives the promise. Therefore, Akka says very clearly, there are two things you can never get back. The time that you have lost, the word you have spoken, the opportunities you have lost. Opportunities knock our doors, we do less. For example, you have an opportunity to listen to Bhagavat Gita. By chance, we don't want to do it. It's an opportunity lost. Probably you can get another chance. But you have spoken your word, you cannot take it back. So your choice of guna starts from that time before you open your mouth. That's what Akka says, is that if you speak less and have your mind broad. Yesterday poem we read in the satsang. Nirvana manamum. Irikindra manamum, nirvana manamum. So this is what we see, the broader mind and the thought. They should be follow each other. Therefore relations last very long. So when it comes to the last chapter, the 18th chapter, it's a beautiful executive summary of what is contained in all the first chapter to last chapter. He once again talks about doubt. A person who has got doubt, he can never be redeemed. And a person who acts properly understands there are 5 instruments that are required. There is a goal. First you must have a goal. And there are instruments to help you. There are people to help you. There is opportunity, the circumstances that help you. All these 4 can make you achieve something, but you cannot achieve something without the grace of God. Unless there is Ishvara Sankalpa, you cannot achieve anything. Therefore, whatever I achieve, there are 5 things behind us. There is a goal, there are instruments, there are people who have helped me, and there is the right time to get that act accomplished. The right time can arise only when God wills it. When there are 5 things behind us, we say, I have done this.
it is not only my effort. If you are able to perform this kind of a homam, satisfy everybody, everybody is happy. It does not happen just because somebody in Bangalore chapter wished it. The wish itself was given by Akka. The team was given by Akka. The Guru was chosen by Akka. Homa Dirivams are chosen by Akka. Therefore, it is Akka doing yajna for herself. If I am able to live in this thought every moment, I am a realized soul. Every moment I think I have done it. Intellect has no role to play in that. Meena has role to play into that. If I say all these things, it's ego. Therefore, what is it? Every time, you understand that you can be made a failure by circumstances. You can be made a success by circumstances. If you're able to understand it, you are neutral to success or failure. Actually, there is no failure for you. There is no success for you. It's a life which flows. He says that you should understand that you are a river. If you don't understand you are a river, you don't know yourself. If you understand you are a river, your goal is to go and merge into ocean. Therefore, what happens to a river? A river comes from mountain, it doesn't go back to mountain. A river flows, carries everything from the mountain, all the nutrients, and makes everything fertile, gives us a water which is nourishing us. The river carries small pebbles with it. When it finds a hard rock, it doesn't try to disturb, it goes around it. Ganga flows, people pray to her, she accepts it. People dip in her to get rid of their sins, she removes their sins. People do arati to her, she accepts it. People dirty her, she tolerates it. Human beings, they are greedy, they don't want to live near the river, they want to live away there, therefore they build dams. They try to stagnate Ganga. She doesn't bother. You stagnate me, you release me, still I will nourish. Once you release me, I will go into the ocean. You stagnate me so much, I evaporate. I evaporate only to become a cloud, once again come back as a rain and continue my journey. I will not stop my journey till I merge into ocean. We are all waves in the ocean. We think we are waves, therefore we live for a short time. If you think these are the waves is generated by the ocean, the same water in the deep ocean which is still, that is me, when I am swayed by the worldly circumstances, I become a wave, I don't understand, I get disturbed. But if I understand, I can go back. Because the ocean never dries. He accepts any amount of water that goes in. That water is devotion. And he says that if you want to understand this, don't do anything, please surrender unto me. If you surrender unto me, Ananya Chintiyate, I will take care of you. I will give you all facilities. I will ensure you retain them. The simple thing, they will chant that and then we'll start with the sahasranama puja. I think it taken more time than we needed. Thank you. Thank you for your patience. ॐ श्री परमात्मने नमः अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयो अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रज्ञम् एव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं तज्ज्ञानं मत्तं मम नमः तत्क्षेत्रं यच्च यद्दृच्च यद्विकार्य तदश्च यत् स च यो यत्प्रभावस्य तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छाद्वेषसुखं दुःखं
సంఘాతశ్చేతనాధృతిः ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం అమానిత్వమదంభిత్వం అహింసాక్షాంతిరార్జవం ఆచార్యోపాసనం శౌచం స్థైర్యమాత్మవినిగ్రహः ఇంద్రియార్థేషు వైరాగ్యం అనహంకార ఏవ చ జన్మ మృత్యుజరా వ్యాధి దుఃఖదోషానుదర్శనం అసక్తిరణభిష్వంక్యః పుత్రదారగృహాదిషు నిత్యం చ సమచిత్తత్వం ఇష్టానిష్టోపపత్తిషు మయి చానన్యయోగేన భక్తిరవ్యభిచారిణీ వివిక్తదేశసేవత్వం అరదిర్జన సంసది అధ్యాత్మజ్ఞానమిత్యత్వం తత్వజ్ఞానార్థదర్శనం ఏతజ్ఞానమితి ప్రోక్తం అజ్ఞానం యతజోన్యథా జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వాత్మపదస్మృష్ణతే అనాదిమత్పరం బ్రహ్మ నసత్తన్నాసం ఉచ్యతే సత్తన్న అసదుచ్యతే సర్వతః పాణిపాదం తత్ సర్వతో అక్షశిరోముఖం సర్వతః సుతిమల్లోకే సర్వమావృత్య తిష్టతి సర్వేంద్రియగుణాభాసం సర్వేంద్రియవివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృ చ బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ యత్ అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూతకర్తృ చ తజ్ఞేయం గ్రసిష్ఠప్రభ విష్ణు చ జ్యోతిషామపి తజ్జ్యోతిః తమసః పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య నిశ్చితం ఇది క్షేత్రం తదా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే ప్రకృతిం పురుషం చైవ విద్యానాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్ కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య సదసద్యో నిజన్మసో ఉపద్రష్టానుమంతా చ భర్తా భోక్తా మహేశ్వరః పరమాత్మేతి చాప్యుక్తో దేహేऽస్మిన్ పురుషః పరః ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వదా వర్తమానోऽపి న స భూయోऽపి జాయతే ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మనా అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే అన్యే తేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరంత్యేవ మృత్యుం శృతిపరాయణాః యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్బుద్ధి భరతర్షభ సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం అవినశ్యంతం యః పశ్యతి స పశ్యతి సమం పశ్యన్ హి సర్వత్ర సమవస్థితం ఈశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తదాత్మానం అకర్తారం స పశ్యతి యదా భూతపృథగ్భావం ఏకస్తమనుపశ్యతి తద ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా అనాదిత్వాన్ నిర్గుణత్వాద్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే యథా సర్వగతం సౌక్ష్మ్యాద్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే యథా ప్రాకర్ష్యతే కః కృష్ణం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృష్ణం ప్రకాశయతి భారత క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతిమోక్షం చ ఏ విదుర్యాన్తి తే పరం ఓం తత్సదితి భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే క్షేత్రజ్ఞ విభాగయోగో నామ త్రయోదశోऽధ్యాయः శ్రీకృష్ణార్పణమస్తు ఓం శ్రీమాత్మనే నమః అథ చతుర్థోऽధ్యాయः గుణత్రయ విభాగయోగः శ్రీభగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిమిదో గతాః ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేऽపి నోపజాయంతే ప్రళయేన వ్యతంతి చ మమ యోనిర్మహద్బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవః సర్వభూతానాం తతో భవతి భారత సర్వయోనిషు కౌంతేయ మూర్తయః సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోనిః
अहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः विबद्धन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिना तमस्तद्ज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयुच्च रजस्तमश्चाभिभूयः सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्येतानि जायन्ते वृद्धे भरतऋषभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तपस्येतानि जायन्ते वृद्धे गुरुनन्दन यदा सत्त्वे प्रवृद्धेतो प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणा सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं सुखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सर्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गणेभ्यः कर्तारं यथा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं योऽधिगच्छति गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्ममृत्युजरा दुःखैः विमुक्तोऽमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अनीतो भवति प्रभो किमाचारः कथं चैतां त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव नद्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योपतिष्ठन्ति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः समुच्यते मां च योग्यभिचारेण भक्तियोगेन सेवते स गुणान् समपतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः श्रीकृष्णार्पणमस्तु ॐ परमात्मने नमः अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमधः शाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य वर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वप्रवृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये इतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या निवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्ज्ञैः गच्छन्त्यमूढा पदमव्ययन्तत् न तद्भासयते सूर्यो न शशाङ्को न च पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि वर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राममेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं
मूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्छन्द्रमसि यच्छाग्नौ तच्चेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णाभिश्चौषधीः सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं प्रतिसन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरक्षाक्षरमेव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षरमुच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढः जानन्ति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः कृष्णार्पणमस्तु ॐ श्रीपरमात्मने नमः अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सर्वशं शुद्धिः ज्ञानयोगव्यवस्थितः ज्ञानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दया भूतेष्वलोलुप्तं मार्दवं ह्रीरचापलं तेजः क्षमा धृतिः शौचम् अद्रोहो ज्ञातिमानिता भवन्ति सम्पदं देवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवीं सम्पद्विमोक्ष्याय निमध्यायासुरीमता माशु च सम्पदं देवीम् अभिजातोऽसि पाण्डवः गौभूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त असुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नाभिचाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठितं ते जगदाहुरनीश्वरम् अपरम् अपरसम्भूतं किमन्यत्याहं कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगदोहिताः काममाश्रित्य दुष्पूरं दम्भमानमदन्विताः मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्तेषु चिन्मृताः चिन्तामपरिमेयाञ्च प्रलयान्तमुपाश्रिताः कामोपभोगोपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेयार्थसञ्चयन् मध्यमया लब्धम् इदं प्राप्ते मनोरथम् इदम् अस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः अनिश्ये चापराणपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशे मया वक्ष्ये वास्यामि मोद्दिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्त मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा धनमानदवान्विताः यजन्ते नाम यज्ञैस्ते दम्भोनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः माम् आत्मम् अपरं देहेषु प्रतिद्विष्णोऽभ्यसूयकाः तानहं विशुतक्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रम् अश्नुमान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय
ततो यान्त्यविधवां गतिं त्रिविधं नरकस्येवं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतन्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तपोद्वारे स्त्रिभिर्नरः आचारयत्यात्मनः श्रेयः ततो याति परां गतिं यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधो नोक्तं कर्मकर्तुमिहार्हसि ओम तत्सदिति। भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पत्तिविभागयोगो नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु। ओम श्रीपरमात्मने नमः। सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमा। श्रीभगवानुवाच त्रिधिवार्वदां मां भुजा सात्विके राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव च यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मांसैवान्तः शरीरस्थं तान् विद्यासुरनिश्चितान्। आहारस्त्वभिसर्वस्य त्रिविधो भविता प्रिया यज्ञस्तपस्तदाधानं तेषां वेदनं शृणु आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहाराः सात्विकप्रियाः कट्वां ललवनात् तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्ठाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं चिकिते उच्छिष्टमभिजामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो च युज्यते यष्टव्यमेवेति मनः समादाय स सात्विकः अभिसन्दाय तु फलं दम्भार्थमपि चैवयते इत्यजे भरतश्रेष्ठ सम्यज्ञं विद्धि राजसं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसाच्च शरीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्ये प्रियहितं जगते स्वाध्यायाभ्यसनं चैव वाङ्मयं तपमुच्यते मनःप्रसादः सौम्यत्वं मौनमात्मविगर्गः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यदे क्रियते तदिह प्रोक्तं राजसं जलमद्रुवं मूढग्राहेणात्मनो यत्पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसम् उदाहृतं दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च यद्दानं सात्विकं स्मृतं प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले अद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञानं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशे ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विजितास्फुरा तस्मादोमित्यदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रमुच्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ उच्यते यज्ञे तपसि दाने च स्थितिः सदिति योच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं
तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च सत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तादशोऽध्यायः। कृष्णार्पणमस्तु। ॐ श्रीपरमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसन्न्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च हृषीकेश पृथक् केशिनिषोधन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः त्याजदं दोषविद्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषं व्याघ्र त्रिविधः प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि च मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमं नियतस्तस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशो भयान्त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म यतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शुक्यं शक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अग्निष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यते कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतयः तत्रैदं सति कर्तारम् आत्मानं केवलं धियः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हि कन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्यमवीक्षिते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णवेदस्मिन् कार्ये सक्तमहैतुकम् अतत्वार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतकृतम् अपलप्रेप्सुना कर्म यत्तः सात्विकमुच्यते यत्तु कामेप्सुना कर्म साङ्कारेण स वा पुनः क्रियते बहुलालस्यं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तामसं समुच्यते मुक्तसङ्गो अनहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मकोशिषी हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामसमुच्यते बुद्धेर्भेदं कृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्यो भयाभये
बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा वृथा सर्वार्थान् विपरीतांश्च बुद्धिं सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियविक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्वा धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यथा स्वप्नं भयं शोकं विषादं मदमेव च न बिभज्यन्ति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे अमृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा विदिदेशेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्रह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमो दमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यलानयनं दानम् ईश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतसिद्धिं यथा विन्दति तच्छृणो यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मास्त्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय इष्टाज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं यम्य च शब्दादीन् विषयां त्यक्त्वा रागद्वेषो विरुध्य च विभक्तसेव लग्वासी यतवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिः लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशदे तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादाववाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि वैसन्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुःखानि मत्प्रासादरिष्यति अथ चेत्त्वहम् अहङ्कारान् अश्रोष्यति विनङ्क्षति यदहङ्कारमाश्रित्य अयोत्स इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां वियोक्षति स्वभावजेन कौन्तेय विबद्धस्वेन कर्मणा कर्तुं नेच्छति यन्मोहात् करिष्यस्य वशोऽपि तते ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यत्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यति शाश्वताम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया मृष्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढोऽमिति ततो वक्ष्यामि ते हितं
मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यति सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नापस्वस्यय नाभक्ताय कदाचन नाचाश्रूष्यते वाच्यं न च मां योऽभ्यसूयति य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अध्येष्यते च एवं प्रम्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यापिति मे मतिः श्रद्धावान् अनसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्ध्वा तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं मम सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादिमिमम श्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्युतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादं विममद्भुतं केशवार्जुनयोः पुण्यं दृश्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् दृश्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवाणीतिर्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवाणीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः श्रीकृष्णार्पणमस्तु यदक्षरपदभ्रष्टं तं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन कायेन वाचा हरे राम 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 हरे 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 कृष्ण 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 हरे हरे न्यूनातिरिक्तं सर्वं सुगुणमस्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि सर्वं कृष्णार्पणमस्तु सर्वलोकाः समस्ताः सुखिनो भवन्तु ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति
We'll now start with the Krishna Sahasranamam and Lakshmi Sahasranamam Pooja. Thank you. ओम केशाञ्चित्प्रभुंसां विकसितमनसां भाललीलाविलासं केशां गोपाललीलाङ्गितरसिकतनुः वेणुवाद्येन देवं केशां वामसमाजे जनितमनसिजो दैत्यदत्पापहव्यं ज्ञात्वा भिन्नाभिलाषं सजयति जगताम् ईश्वरस्तातृसोऽभूत् क्षीराब्दौ कृतसंस्तवः सुरगणैः ब्रह्मादिभिः पण्डितैः प्रोद्भूता वासुदेवः सत्मनिमुखा चिक्रीडयो गोकुले कंसत्वं सकृते जगाममधुरां सारामसत्वारकां गोपालोऽखिल गोपिका जनसतः पायात्सनः ॐ श्रीकृष्णाय नमः ॐ श्रीवल्लभाय नमः ॐ सार्ङ्गिणे नमः ॐ विश्वक्सेनाय नमः ॐ स्वसिद्धिदाय नमः ॐ क्षीरोदधाम्ने नमः ॐ योगेशाय नमः ॐ शेषदायिने नमः ॐ जगन्मयाय नमः ॐ भक्तिगम्याय नमः ॐ त्रयीमूर्तये नमः ॐ परात्तत्वसुधात्सुधाय नमः ॐ देवदेवाय नमः ॐ दयासिन्धवे नमः ॐ देवाय नमः ॐ देवशिखामणे नमः ॐ शुकभावाय नमः ॐ शुकाधाराय नमः ॐ मुकुन्दाय नमः ॐ मुदिदासयाय नमः ॐ अविक्रियाय नमः ॐ क्रियामूर्तये नमः ॐ अध्यात्मस्वस्थस्वरूपभवते नमः ॐ शिष्टाभिलक्ष्याय नमः ॐ भूतात्मने नमः ॐ धर्मत्राणात्तचेष्टिताय नमः ॐ अन्तर्यामिने नमः ॐ कालरूपाय नमः ॐ कालावयसाक्षिणे नमः ॐ वसुधारासकरणाय नमः ॐ नारदाप्रेरणोन्मुखाय नमः ॐ प्रभूष्णवे नमः ॐ नारदोद्गीताय नमः ॐ लोकरक्षापरायणाय नमः रौहीनयकृतानन्दाय नमः ॐ योगज्ञाननियोजकाय नमः ॐ महागुहान्ताय नमः ॐ निक्षिप्ताय नमः ॐ पुराणवंशे नमः ॐ आत्मवते नमः ॐ सूरवंशकतये नमः ॐ सौरये नमः ॐ कंसशङ्काविषादकृतये नमः ॐ वसुदेवोल्लसत्सक्ते नमः ॐ देवक्यष्टभगद्भगाय नमः ॐ वसुदेवसुधाय नमः ॐ श्रीमते नमः ॐ देवकीनन्दनाय नमः ॐ हरये नमः ॐ आश्चर्यबालाय नमः ॐ श्रीवत्सलक्ष्मवक्षसे नमः ॐ चतुर्भुजाय नमः ॐ शुभावोत्कृष्टसद्भावाय नमः ॐ कृष्णाष्टाभ्यन्तसम्भवाय नमः ॐ प्राजापत्याक्षसम्भूताय नमः ॐ निशीतसमयोदिताय नमः ॐ शङ्खचक्रकथापद्मपाणये नमः ॐ पद्मनिपेक्षणाय नमः ॐ किरीटिने नमः ॐ कौस्तुभोरस्काय नमः ॐ स्फुरत्यन्मकरकुण्डलाय नमः ॐ पीतवासते नमः ॐ कनश्यामाय नमः ॐ कुञ्चिताञ्चितगुणान्ताय नमः ॐ सुव्याक्तव्यक्ताभरणाय नमः ॐ
ओम बालाय नमः ओम पर्यङ्कनित्रालये नमः ओम मुखार्पितपदाङ्कुलये नमः ओम अञ्जनस्निग्धनयनाय नमः ओम पर्यायाङ्कुरितस्मिताय नमः ओम लीलाक्षाय नमः ओम तरलोकाय नमः ओम शकटासुरवञ्चनाय नमः ओम जुदोदिसस्तस्वाय नमः ओम मन्त्रभूतजलालुप्ताय नमः ओम यशोदोत्सवसङ्कल्प शङ्खपर्यङ्काय नमः ओम यशोदामुखवीक्षकाय नमः ओम यशोदास्तन्यमुदिताय नमः ओम तृणावर्तिस्तुतः सुत्सकाय नमः ओम तृणावर्तासुरध्वंसिने नमः मातृविस्फुरकारकाय नमः ओम प्रशस्तनामकरणाय नमः ओम जानुसङ्क्रमणोत्सुकाय नमः ओम जालम्बी कुडिकारनाय नमः ओम कोशकोपप्रकर्षणाय नमः ओम सुमुखप्रतिबिम्बार्थिने नमः ओम क्रीव्याग्वग्रनगोज्ज्वलाय नमः ओम बङ्गानुलेपचुरिचुराय नमः ओम मांसलोरुकटीतटाय नमः ओम कृष्णजानुकरत्वंसनाय नमः ओम प्रतिबिम्बानुकारकृते नमः ओम अव्यक्तवर्णवृद्धये नमः ओम समितिलक्ष रथोत्तमाय नमः ओम दात्रीकरसमालम्बिने नमः ओम प्रस्कलचित्रसङ्क्रमायाय नमः ओम अनुरूपवसत्याय नमः ओम चारुकौमार चापलाय नमः ओम वत्सपुत्समाकृष्टाय नमः ओम वत्सपुच्छविकर्षणाय नमः ओम विस्मारिधान्य व्यापाराय नमः ओम गोपगोपीमुदावकाय नमः ओम अकालध्वंस निर्मोक्त्रे नमः ओम रजव्यात्र्योष सुस्मिताय नमः ओम नवनीतमहोचोराय नमः ओम तारकाकारदायकाय नमः ओम पीठोलु कलशोभनाय नमः ओम क्षीरभाण्डविभेदनाय नमः ओम सिक्यभाण्डसमाकर्षिणे नमः ओम त्वन्ताकारप्रवेशकृते नमः ओम पूषारत्न प्रकाशाढ्याय नमः ओम गोप्यपालम्बवर्तिसाय नमः ओम पराकदूसरकराय नमः ओम मृत्तक्षणकृतेक्षणाय नमः ओम बालोक्तमृतक ताराम्बाय नमः ओम मित्रान्तर्कूटविग्रहाय नमः ओम कृतसन्त्रासलोलाक्षाय नमः ओम जनने प्रत्ययवागाय नमः ओम मातृत्वस्यान्तवदनाय नमः ओम वत्रक्षराचराय नमः ओम यशोदालालितस्वात्मने नमः ओम स्वयं स्वाच्छद्यमोहनाय नमः ओम सवित्रीष्टेकसंसृष्टाय नमः ओम सवित्रीस्तनलोलुभाय नमः ओम नवनीतार्थ प्रक्वाय नमः ओम नवानीतमहाशयाय नमः ओम वृषाकोपप्रकम्पोष्टाय नमः ओम कोष्ठाङ्ग्रविलोकनाय नमः ओम दधिमन्तकटीपयत्रे नमः ओम किणीक्त्वारसूचिताय नमः ओम हय्यङ्कवीनरसिकाय नमः ओम वृषाश्रये नमः ओम सौर्यसङ्गिताय नमः ओम जरणीश्रमविद्यात्रे नमः ओम दामबन्धनियन्त्रिताय नमः ओम दामाकल्पाय नमः ओम चलाभाङ्गाय नमः ओम काटोलु उलुकबन्धनाय नमः ओम आकृष्टोलुकाय नमः ओम अनन्ताय नमः ओम कुबेरसुधा शापविदे नमः ओम नारदोग्नि परामर्शिते नमः ओम यमलार्जुनभञ्जनाय नमः ओम धनदात्मज सङ्गुष्ठाय नमः ओम नन्दमोजितबन्धनाय नमः ओम बालगोत्कीर्तननिरताय नमः ओम वाग्नोक्षोभोदितप्रियाय नमः ओम आत्मज्ञाय नमः ओम मित्रवासकराय नमः ओम गोपीगीतगुणाद्वयाय नमः ओम प्रस्थान शकटारूढाय नमः ओम वृन्दावनकृतालयाय नमः ओम गोवत्स बाल नैकाग्राय नमः ओम नानाक्रीडापरिच्छदाय नमः ओम क्षेपण्ये नमः ओम क्षेपणप्रीताय नमः ओम वेणुवाद्यविशारदाय नमः ओम वृषद्वंसत्वानुकारणाय नमः ओम वृषद्वानविटम्भनाय नमः नियुक्तलीलासंहृष्टाय नमः ओम कूचानुकृत कोकिलाय नमः ओम उपात्तहंस समगमनाय नमः ओम सर्वजन्तुऋतानुकृते नमः ओम भृङ्गानुकारिणे नमः ओम दद्यण्डगोचोराय नमः ओम वत्सपुरस्सराय नमः ओम बलिने नमः ओम बकासुरग्राहिणे नमः ओम भगदालुप्रदाहकाय नमः ओम पीतगोपापगभूताय नमः ओम बकसञ्जुवितारणाय नमः ओम बकासुराय नमः ओम गोपालाय नमः ओम बालाय नमः ओम बालाद्भुत कहाय नमः ओम बलभद्रसमाश्लिष्टाय नमः ओम कृतक्रीडानिलयायतनाय नमः ओम क्रीडासेतुनिदानज्ञाय नमः ओम प्लवङ्गाय नमः ओम प्लवनाय नमः ओम अद्भुताय नमः ओम कन्दुकक्रीडाय नमः ओम लुप्तनन्दादिभववेदनाय नमः ओम सुमनालङ्कृत शिरसे नमः ओम साधुनिक्ताग्रसिक्यवृते नमः ओम कुञ्जाप्रालम्बनच्छनाय नमः ओम रौकवेषकृते नमः ओम वद्यासनप्रियाय नमः ओम शृङ्गरवाकारित वत्सकाय नमः ओम मनोज्ञपल्ल पल्लवोत्तंस पुष्पस्वेच्छान्त षट्पदाय नमः मञ्जुसिञ्जितमञ्जिरे चरणाय नमः ओम खाकङ्गणाय नमः ओम अन्योन्यशासनाय नमः ओम क्रीडापटवे नमः ओम परम
कैतवाय नमः ओम प्रदित्वान प्रमुदिताय नमः ओम साका चतुर संक्रमाय नमः ओम अगतारवसंहर्त्रे नमः ओम वृद विघ्न विनाशकाय नमः ओम वृद संजीवनाय नमः ओम श्रेयोनदये नमः ओम दानव मुक्तिदाय नमः ओम कालिंदी पुलिनाशिनाय नमः ओम शखभुक्त व्रजा कट्पाय नमः ओम कटाक्ष कक्षा जडवृंद्यस्तवयनवे नमः ओम वल्लभज्येष्ठिताय नमः ओम भुजसंत्यन्द्रस्त शृंगवेत्राय नमः ओम सुचिस्मिताय नमः ओम वामपाणिस्थ धन्यन्तकबलाय नमः ओम कलभाषणाय नमः ओम अंगुल्यन्तरविन्यस्तबलाय नमः ओम परमाभावनाय नमः ओम अदृशदर्शनकान्तेशिने नमः ओम वल्लभार्प गपीतीग्ने नमः ओम अदृष्टवत्स बहिरङ्गुराय नमः ओम ब्रह्म विज्ञान वैभवाय नमः ओम गोवत्सवत्सवाद्वेषिणे नमः ओम विराट पुरुष विग्रहाय नमः ओम स्वसंकल्पानुरूपाय नमः ओम अर्थाय नमः ओम वत्साय नमः ओम वत्सरूपधृते नमः ओम यथा वत्सक्रियारूपाय नमः ओम यथास्थान निवेशनाय नमः ओम यथा व्रजार्प बकारकाराय नमः ओम गोगोपीस्तनन्दवाय नमः ओम सुखिने नमः ओम शिराय नमः ओम बलाय नमः ओम हिताय नमः ओम दान्ताय नमः ओम ब्रह्म विज्ञात वैभवाय नमः ओम चित्रशक्ते नमः ओम यालिनीलाय नमः ओम विष्णुगोवत्सवत्सनाभाय नमः ओम ब्रह्मत्र त्रपाकाराय नमः ओम धातुस्तुताय नमः ओम सर्वार्थसाधकाय नमः ओम ब्रह्मणे नमः ओम ब्रह्ममयाय नमः ओम अव्यक्ताय नमः ओम तेजोरूपाय नमः ओम सुखात्मकाय नमः ओम निरुक्ताय नमः ओम व्याकृते नमः ओम व्यक्ताय नमः ओम निरालंबन पावनाय नमः ओम प्रभविट्टे नमः ओम अदंत्रिकाय नमः ओम देववक्षार्थरूपधृते नमः ओम अकामाय नमः ओम सर्ववेतादे नमः ओम अनीयसे नमः ओम स्थूलरूपधृते नमः ओम व्यापने नमः ओम व्याप्याय नमः ओम कृपागत्रे नमः ओम विचित्रासारसम्मदाय नमः ओम चन्तोमयाय नमः ओम प्रधानात्मने नमः ओम मूर्धाय नमः ओम मूर्तव्याकृते नमः ओम अनेकमूर्तये नमः ओम अक्रोधाय नमः ओम परस्त्वे नमः ओम प्रकृते नमः ओम अक्रमाय नमः ओम सकलावरणोपेदाय नमः ओम सर्वदेवाय नमः ओम महेश्वराय नमः ओम महाप्रभावनाय नमः ओम पूर्ववत्साय नमः ओम वत्सपदर्शकाय नमः ओम कृष्णाय नमः ओम यादवाय नमः ओम गोपालाय नमः ओम गोपालोकन हर्षिताय नमः ओम स्मितेक्षर हर्षिताय नमः ओम ब्रह्मणे नमः ओम भक्तवत्सलाय नमः ओम वाक्प्रियाय नमः ओम ब्रह्मानंद शास्त्रद सौदांघ्रे नमः ओम लीला वैचित्र्य गोविताय नमः ओम बलभद्रैक हृदयाय नमः ओम नामाकारित गोकुलाय नमः ओम गोपालपालकाय नमः ओम भव्याय नमः ओम रज्जुयज्ञोपवीतवते नमः ओम वृक्षच्छायागदाय नमः ओम गोपोत्सङ्कोपकर्णाय नमः ओम गोपसंवाहित पताय नमः ओम गोपव्यजनवीजिताय नमः ओम गोपकान सुकोन्निद्राय नमः ओम श्रीधामार्जित सौहृदयाय नमः ओम सुनंत सुकृते नमः ओम एकात्मने नमः ओम सुबल प्राणज्ञानाय नमः ओम वरकृत क्रीडाय नमः ओम बलपातिरेणुकाय नमः ओम गोपी सौभाग्य संभाव्याय नमः ओम गोधूली चुरितालकाय नमः ओम गोपी विरग संताप्ताय नमः ओम गोपिकागत मंजनाय नमः ओम प्रलंब भागवे नमः ओम उत्पुल्ल पुंडरीका वदनामदं मुसकाय नमः ओम विलास ललिता स्मेर गर्भलीलावलोकनाय नमः ओम सृक्भूषणाय अनुपेट्याय नमः ओम जनुपकृततान्तभुजे नमः ओम वरसय्यासाय नमः ओम राता प्रेम सल्लाप निवृत्ताय नमः ओम यमुनातटसञ्चारिणे नमः ओम विषार्तव्रजहर्षसाय नमः ओम काली यद्रोधजनकाय नमः ओम वृत्तागिकुल वेष्ठिताय नमः ओम कालीयागि पनारङ्गनटाय नमः ओम कालीयमर्दनाय नमः ओम नागभक्तिस्तुताय नमः ओम प्रीताय नमः ओम नानावेश समृद्धिकृते नमः ओम अभिविश्वक्तसे नमः ओम आत्मेशाय नमः ओम सर्वेश्वराय नमः ओम स्तोत्रकात्मने नमः ओम स्तुतिप्रियाय नमः ओम सर्वगुणाय नमः ओम प्रसिद्धाय नमः ओम सर्वसात्वदाय नमः ओम अकुण्ठधाम्ने नमः ओम चन्द्रार्कदृष्टये नमः ओम आकाशनमनाय नमः ओम अनिर्देश्यगते नमः ओम नागावनितापतिक ऐक्षकाय नमः ओम स्वाङ्घ्रिमुद्राङ्गनागेन्द्रमूर्धे नमः ओम काली संस्तुताय नमः ओम अवयाय नमः
ओम विश्वदक्षिते नमः ओम सुदोत्तमगुणाय नमः ओम प्रभवे नमः ओम अहमात्मने नमः ओम मरुत्प्राणाय नमः ओम परमात्मने नमः ओम दुशीर्षवते नमः ओम नाकोपाय नगरिष्ठात्मने नमः ओम क्रोधोत्सारिक कालिजाय नमः ओम बलभद्र सुकालपाय नमः ओम गोपालिंगन निर्वृताय नमः ओम दावाग्निपीत गोपाल गोप्त्रे नमः ओम दावाग्निनाशकाय नमः ओम नयनाच्छादन क्रीडालंबनाय नमः ओम नृपज्येष्ठिताय नमः ओम काकपक्षधराय नमः ओम सौम्याय नमः ओम बलभागाय नमः ओम केलिमते नमः ओम बलबाधित दुर्दर्श प्रपलंबाय नमः ओम बलवत्सलाय नमः ओम मुज्जाडव्यग्नि शमनाय नमः ओम प्रावृत्काल विनोदनाय नमः विनोदवते नमः ओम शिलान्यस्तदानृते नमः ओम दैत्यसंवत्रे नमः ओम सात्वलासनाय नमः ओम सदाब्द गोपिकोद्गीताय नमः ओम कन्निकारावतंसकाय नमः ओम नटवेषधराय नमः ओम पद्ममालंगाय नमः ओम गोपिकावृताय नमः ओम गोपी मनोहर बांकाय नमः ओम वेणुवादन तत्पराय नमः ओम विन्यस्तवदनाम्भोजकाय नमः ओम सारुसप्तकृतासनाय नमः ओम बिम्बादरार्पित उतार वेणवे नमः ओम विश्वमोहनाय नमः ओम श्रद्धि संवर्णिताय नमः ओम श्रोप्य वेणुनाथाय नमः ओम श्रुतिप्रियाय नमः ओम गोकोप गोपीजनमेप्यवे नमः ओम परम ब्रह्मेन्द्रादि अभिवंदिताय नमः ओम गीतास्मृति सरितोराय नमः ओम नारायणानंदितपर्हिणे नमः ओम रागपल्लव पल्लविदस्थानवे नमः ओम गीतानमितपाताय नमः ओम विस्मारि तत्रुनाग्रसाग्रासमृगाय नमः ओम मृगविलोपिताय नमः ओम व्याघ्रादिहिंस सगजवैरकर्त्रे नमः ओम सुखाय नमः ओम काटोदीरित गोवृन्दाय नमः ओम प्रमोदकर्णित धर्णकाय नमः ओम निष्पद्यान ब्रह्मादि वीक्षिताय नमः ओम विश्ववन्दिताय नमः ओम साकोत्कर्ण सकुन्धौकाय नमः ओम चत्रायित वलाककाय नमः ओम प्रसन्नाय नमः ओम परमानन्दाय नमः ओम चित्रायित चराचराय नमः ओम गोपी गोमा कामधनयाय नमः ओम गोपी कुज कुंकुम मुद्रिताय नमः ओम कोपकन्या जलक्रीडागृष्टाय नमः ओम गोप्यंसा उपकृते नमः ओम स्कन्दारोपित गोप श्रीवासते नमः ओम कुंदनबलमिताय नमः ओम गोपीनेत्रोत्पलशासिते नमः ओम गोपिकाया चिदांशुकाय नमः ओम गोपी नमस्क्रियादेष्ट्रे नमः ओम गोप्येक एकरवन्दिताय नमः ओम गोप्यज्ञ विशेषार्थिने नमः ओम गोपीक्रीडा विलोपिताय नमः ओम शान्तवास स्फुरत् गोपीकृताञ्जलये नमः ओम अखापकाय नमः ओम गोपिकेलित विलासत्तिने नमः ओम गोपी संपूर्णकामदाय नमः ओम गोपस्त्री वस्त्रताय नमः ओम गोपी चित्रचोराय नमः ओम कुतूहलिने नमः ओम वृंदावन प्रियाय नमः ओम गोपबंधवे नमः ओम यज्वान्नया चित्रे नमः ओम यज्ञेशाय नमः ओम यज्ञभावज्ञाय नमः ओम यज्ञपद्यपिवाञ्छिताय नमः ओम मुनिपत्नी विदीर्णान्ततृप्ताय नमः ओम मुनिवधूप्रियाय नमः ओम द्विजपत्य अभिभावज्ञाय नमः ओम द्विजपत्नी वरप्रदाय नमः ओम प्रसृत सतिमोक्षप्रदाय नमः ओम द्विजविमोहिताय नमः मुनिज्ञानप्रदाय नमः ओम यज्ञवस्तुदाय नमः ओम वासवयागवते नमः ओम पितृप्रोक्त क्रियारूप षष्ठयामकप निवारणाय नमः ओम सकार चक्रामरिषकराय नमः ओम शक्रवृष्टि प्रसवनोन्मुखाय नमः ओम गोवर्धन जनरताय नमः गोपगोवर्धनत्राणतत्पराय नमः ओम गोवर्धनगरिजत्र चण्ड भुजार्घलाय नमः ओम सप्ताग वितृतात्रीन्द्राय नमः ओम मोहवागन गर्भग्ने नमः ओम भुजाग्र उपरि विन्यस्त क्षमाधाराय नमः ओम क्षमाप्रते नमः ओम अच्युताय नमः ओम स्वस्थानस्थापितगिरये नमः ओम गोपी दत्यक्षतार्चिताय नमः ओम सुमनसे नमः ओम सुमनो वृष्टिगृष्टाय नमः ओम वासववन्दिताय नमः ओम कामधेनु भयपूराभिषिक्ताय नमः ओम सुरभिस्तुताय नमः ओम तरांग्रे नमः ओम ओषधिग्रोम्ने नमः ओम धर्मगोप्त्रे नमः ओम मनोमयाय नमः ओम ज्ञानयज्ञप्रियाय नमः ओम शास्त्रनेत्राय नमः ओम सर्वार्थसारथे नमः ओम ऐरावत करानेत वियत्गंगाप्लुताय नमः ओम विभवे नमः ओम ब्रह्माभिषिक्ताय नमः ओम गोगोप्त्रे नमः ओम सर्वलोक शुभंकराय नमः ओम सर्ववेदमयाय नमः ओम मग्ननान्वेषिणे नमः ओम पितृप्रियाय नमः ओम वरुणोदीरितान्मोक्ष
गौस्तुभाय नमः ओम वरुणार्चिताय नमः ओम वरुणानेतजनकाय नमः ओम गोपज्ञानतात्मवैभवाय नमः ओम स्वर्गालोक लोकसंहृष्ट गोपावर्गत्रिवर्गदाय नमः ओम ब्रह्म कृत्कोपिताय नमः ओम गोपृष्ठे नमः ओम ब्रह्मतत्पराय नमः ओम शरच्चन्द्रविहारात्काय नमः ओम श्रीपते नमः ओम वसकाय नमः ओम क्षमाय नमः ओम भयावकाय नमः ओम भर्तृयुक्तगोपिकाध्यानगोचराय नमः ओम गोपिकानयनास्वाध्याय नमः ओम गोपीनर्मोग्निर्वृताय नमः ओम गोपिकामानहरणाय नमः ओम गोपिकासतयूतपाय नमः ओम वैजयन्तीश्रकाकल्पाय नमः ओम गोपिकामानवर्धनाय नमः ओम गोपकान्तासुनिर्धेष्ट्रे नमः ओम कान्ताय नमः ओम मन्मथमन्मदाय नमः ओम स्वात्मास्य दत्तताम्बूलाय नमः ओम बलितोत्कृष्टयौवनाय नमः वल्लभेस्तन सक्ताक्षाय नमः ओम वल्लभी प्रेम शालिताय नमः ओम गोपीचैलाञ्च सदासीनाय नमः ओम गोपीनेत्राब्ज षट्पदाय नमः ओम रासक्रीडा समासक्ताय नमः ओम गोपीमण्डलमण्डलाय नमः ओम गोपीहेममनिश्रेणि मध्येन्द्रमणये नमः ओम उज्ज्वलाय नमः ओम विद्याधरेन्दुशुभासाभग्नाय नमः ओम शङ्खशूटाशिरोहराय नमः ओम शङ्खशीटररत्नसम्प्रीणत फलाय नमः ओम अनगाय नमः ओम अरिष्टकृते नमः ओम दुष्टकेसि दैत्यनिषूतनाय नमः ओम सरसाय नमः ओम सस्मितमुखाय नमः ओम सुस्थिराय नमः ओम विरहाकुलाय नमः ओम संकर्षणार्पितप्रीतये नमः ओम अक्रूराद्यानगोचराय नमः ओम अक्रूरसंस्तुताय नमः ओम कूटाय नमः ओम गुणवृत्तिपलक्षिताय नमः ओम प्रमाणगम्याय नमः ओम तन्मात्राय नमः ओम अवयविने नमः ओम बुद्धितत्पराय नमः ओम सर्वप्रमाणप्रमदिने नमः ओम सर्वप्रत्यय साधकाय नमः ओम पुरुषाय नमः ओम प्रधानात्मने नमः ओम विपर्यासविलोचनाय नमः ओम मधुराजन समवीक्ष्याय नमः ओम रजकप्रतिकादनाय नमः ओम विचित्राम्बर संवीताय नमः ओम मालाकार वरप्रदाय नमः ओम गुप्चावक्रत्व निर्मोक्त्रे नमः ओम गुप्चा यौवन राजकाय नमः ओम गुप्चाङ्गरागसुरभये नमः ओम कंसकोदण्डखण्डनाय नमः ओम धीराय नमः ओम कुवलयापीठमर्धनाय नमः ओम कंसपीतिकृते नमः ओम दन्तिदन्धायुधाय नमः ओम रङ्गत्र रासकाय नमः ओम मल्लयुद्धविदे नमः ओम चाणूरात्रहन्त्रे नमः ओम कंसारये नमः ओम देवकी कर्षदायकाय नमः ओम वसुदेव पदानम्भ्राय नमः ओम पितृबन्धविमोचनाय नमः ओम उर्वी भयावकाय नमः ओम भूपाय नमः ओम उग्रसेनाधिपत्यदाय नमः ओम आज्ञास्थित सचिनाथाय नमः ओम सुधर्मा नयनक्षभाय नमः ओम आद्याय नमः ओम द्विजादि सत्कर्त्रे नमः ओम शिष्टाचार प्रदर्शकाय नमः ओम सान्दीपने कृताभ्यस्त विद्याभ्यासैकते नमः ओम सुते नमः ओम पूर्वपेष्टा क्रियादक्षाय नमः ओम पश्चिमोद प्रतिपूजिताय नमः ओम हतपञ्चन प्राप्त पाञ्चजन्याय नमः ओम यमार्चिताय नमः ओम धर्मराजयानीत गुरुपुत्राय नमः ओम उरुग्रमाय नमः ओम उरुपुत्रप्रदाय नमः ओम शास्त्रे नमः ओम मधुराजनमाननाय नमः ओम जामदग्न्य समभ्यर्चाय नमः ओम गोमन्द गिरिसञ्चराय नमः ओम गोमन्द दाव शमनाय नमः ओम गरुडानीत भूषणाय नमः ओम चक्राध्यायुध संशोभिने नमः ओम जरासन्त पदापकाय नमः ओम श्रृबालावनि आलग्नाय नमः ओम श्रीकालात्म राज्यदाय नमः ओम विद्वत्तकालक यवनाय नमः ओम मुसुकुन्दवरप्रदाय नमः ओम आज्ञापितमहाम्भोते नमः ओम द्वारकापुर कल्पनाय नमः ओम द्वारका अनिलयाय नमः ओम रुक्मिणी मानहन्त्रे नमः ओम यदूत्तगाय नमः ओम रुचिराय नमः ओम रुक्मिणी जानये नमः ओम प्रद्युम्न जनकाय नमः ओम प्रभवे नमः ओम अपाकृत त्रिलोकार्थये नमः ओम अनिरुद्ध पितामहाय नमः ओम अनिरुद्ध पदान्वेषिणे नमः ओम चक्रिणे नमः ओम गरुडवाहनाय नमः ओम बाणासुरपुरीप्रोक्त्रे नमः ओम रक्षाज्वलन यन्त्रजिते नमः ओम दूतप्रमद संभ्रम्भाय नमः ओम जितामागेश्वरज्वराय नमः ओम षट्चक्र शक्तिनित्येत्रे नमः ओम भूतवेतालमोहकृते नमः ओम जम्बुत्रिशूलजिते नमः ओम जम्बुजृम्भनाय नमः ओम
संस्तुताय नमः ओम इंद्रियात्मने नमः ओम इंदु हृदयाय नमः ओम सर्वयोगेश्वरेश्वराय नमः ओम आत्मज्ञाननिधये नमः ओम हिरण्यगर्भहृदयाय नमः ओम मोहवर्धनाय नमः ओम मेधाकोशाय नमः ओम तन्मात्र रूपवते नमः ओम इंद्राय नमः ओम अग्निवदनाय नमः ओम कालनाभाय नमः ओम सर्वागमाय नमः ओम अद्वगाय नमः ओम तुरीयाय नमः ओम सर्वदेश साक्षिणे नमः ओम द्वन्द्वारामाय नमः ओम आत्मदूरगाय नमः ओम आज्ञातवारगाय नमः ओम अश्वश्रिये नमः ओम व्याघ्रहृदये विकारवते नमः ओम आत्मप्रदीपाय नमः ओम विज्ञानमात्रात्मने नमः ओम श्रीनिकेतनाय नमः ओम बाणाबाहु वनच्योत्रे नमः ओम महेन्द्र प्रीतिवर्धनाय नमः ओम अनिरुद्ध निरोधज्ञाय नमः ओम जलेशागत गोकुलाय नमः ओम जलेश विजयिने नमः ओम वीराय नमः ओम सत्राजित्ररत्न याचकाय नमः ओम प्रेषणान्वेषणोत्युक्ताय नमः ओम जाम्बवत् कृतरत्नकाय नमः ओम जिदर्शराज तनयाहर्त्रे नमः ओम जाम्बवती प्रियाय नमः ओम सत्यभामा प्रियाय नमः ओम कामाय नमः ओम धन्वसी सतधन शिरोखराय नमः ओम कालिंदीपदे नमः ओम अक्रूरबन्धवे नमः ओम अक्रूररत्नाय नमः ओम कैकेयी रमणाय नमः ओम भद्राभर्त्रे नमः ओम नाग्नजितवाय नमः ओम मात्री मनोहराय नमः ओम शैव्य प्राणबन्धवे नमः ओम उरुक्रमाय नमः ओम सुशीलाधायिने नमः ओम मित्रबिन्दा नेत्रे महोत्सवाय नमः ओम लक्ष्मणवल्लभाय नमः ओम रुद्ध प्रज्ञा ज्योतिषे महापुराय नमः ओम सुरभासा त्रिदिच्छेदिने नमः ओम मुरारये नमः ओम क्रूरयुद्धविदे नमः ओम हयग्रीव शिरोहत्रे नमः ओम सर्वात्मने नमः ओम सर्वदर्शनाय नमः ओम नरकासुरविच्छेत्रे नमः ओम नरकात्मराज्यताय नमः ओम पृथ्वीस्तुताय नमः ओम प्रकाशात्मने नमः ओम हृत्याय नमः ओम यज्ञफलप्रदाय नमः ओम गुणग्राहिणे नमः ओम गुणद्रष्टे नमः कूटस्वात्मानुभूतिने नमः ओम कवये नमः ओम जगदुपद्रष्टरे नमः ओम परमाक्षरविग्रहाय नमः ओम प्रपन्नाय नमः ओम बालकाय नमः ओम मालिने नमः ओम महत्ब्रह्मविवर्धनाय नमः ओम वाच्यवाचकशक्त्यर्थाय नमः ओम सर्वव्यागतसिद्धिताय नमः ओम स्वयं प्रभवे नमः ओम अनिर्वेद्याय नमः ओम सर्वप्रकाशाय नमः ओम चिरन्तनाय नमः ओम नाथात्मने नमः ओम मन्त्रकोटीशाय नमः ओम नानावादनिरोधकाय नमः ओम कन्दर्पकोटिलावण्याय नमः ओम परार्थैकप्रयोजकाय नमः ओम अमरेकतदेवौकाय नमः ओम सन्ध्याकाबन्धमोचकाय नमः ओम षोडशस्त्रीसहस्रेशाय नमः ओम कान्ताय नमः ओम कान्तामनोभवाय नमः ओम क्रीडारत्न रत्नाचलाकृतकर्त्रे नमः ओम वरुणे चन्द्रशोभिताय नमः ओम चक्राभिवन्दिताय नमः ओम चक्रजननीकुण्डलप्रदाय नमः ओम अधीतप्रस्तुतोत्तराय नमः ओम ब्राह्मणोत्कृष्टश्रेष्ठाय नमः ओम पुराणाय नमः ओम संयमिने नमः ओम जन्मालिप्ताय नमः ओम षड्विंशकाय नमः ओम अर्थकाय नमः ओम यशसे नमः ओम अनन्ताय नमः ओम अनन्य आद्यन्तरहिताय नमः ओम सद्गताप्रियाय नमः ओम ब्रह्मबोधाय नमः ओम परानन्दाय नमः ओम पारिजात अपकारकाय नमः ओम पौण्ड्रकप्राणकरणाय नमः ओम काशीराजनिषूधनाय नमः ओम कृत्याकर्मप्रशमनाय नमः ओम विचक्राय नमः ओम वददीक्षिताय नमः ओम हंसविध्वंसनाय नमः ओम साम्भजनकाय नमः ओम डिम्बकाय नमः ओम अर्तनाय नमः ओम मुनये नमः ओम गोत्रे नमः ओम पितृवरप्रदाय नमः ओम सवरदीक्षिताय नमः ओम रतिने नमः ओम सारथ्य निर्देष्ट्रे नमः ओम पाल्गुणाय नमः ओम पाल्गुणिप्रियाय नमः ओम सप्ताब्दिस्तम्भनोद्भूताय नमः ओम हरये नमः ओम सप्ताब्दिवेतनाय नमः ओम आत्मप्रकाशाय नमः ओम पूर्णश्रिये नमः ओम आदिनारायणेक्षिताय नमः ओम विप्रपुत्रप्रदाय नमः ओम सर्वमातृसुतप्रदाय नमः ओम पार्थविस्मयहृदे नमः ओम पार्थप्रणवार्थप्रबोधनाय नमः ओम कैलासयात्रा सुमुखाय नमः ओम पदर्याश्रम बद्र्याश्रम भूषणाय नमः ओम कंठाकर्षणक्रियामौढ्यदोषिताय नमः ओम भक्तवत्सलाय नमः ओम निर्वृन्दादित्येयाय नमः ओम कंठाकर्णवरप्रदाय नमः ओम तपश्चर्यापराय नमः ओम क्षीरवाससे नमः ओम पिङ्काजटाधराय नमः ओम प्रत्यक्षीकृतभूतेशाय नमः ओम शिवस्तोत्रे नमः ओम शिवस्तुताय नमः ओम कृष्णाव्यसर स्वयंवरलोक कौतिकिने नमः ओम सर्वसम्मताय नमः ओम फलरंसपराय नमः ओम फलदर्शित पाण्डवाय नमः ओम यदिवेशार्जुन
अभीष्टदायिने नमः ओं सर्वात्मगोचराय नमः ओं सुभद्रा पाल्गुणोत्प्रवाह उत्वाहकर्त्रे नमः ओं प्रीणितबालगुरुणाय नमः ओं काण्डव आर्चिष्मते नमः ओं मयदानवमोचनाय नमः ओं सुलभाय नमः ओं राजसूर्यागार्वाय नमः ओं युधिष्ठिरनियोजकाय नमः ओं भीमार्तिद जरासन्धाय नमः ओं मगधात्मज राज्यताय नमः ओं राजबन्ध निर्मोक्त्रे नमः ओं राजसूय अग्रभूचनाय नमः ओं चैत्याद्य सकनाय नमः ओं विष्णुस्तुताय नमः ओं सात्वद पूर्जवाय नमः ओं सर्वात्मने नमः ओं अर्थसमाहर्त्रे नमः ओं मन्त्राचल धारकाय नमः ओं यज्ञावधाराय नमः ओं प्रह्लाद प्रतिज्ञा पारिपालकाय नमः ओं बलियज्ञसापाध्वंसिने नमः ओं तृप्तक्षत्रकुलान्तकाय नमः दशग्रीवान्तकाय नमः ओं क्षेत्रे नमः ओं रेवती परप्रेमवल्लभाय नमः ओं सर्व अवतार दृष्टात्रे नमः ओं वेदवाक्य विमोहनाय नमः ओं कलिदोष निराकर्त्रे नमः ओं रसदाम्ने नमः ओं दृढव्रताय नमः ओं अमेयात्मने नमः ओं जगद्वंसने नमः ओं वाग्मिने नमः ओं चैत्यशिरोहराय नमः ओं द्रौपदी रचितस्तोत्राय नमः ओं केशवाय नमः ओं पुरुषोत्तमाय नमः ओं नारायणाय नमः ओं मधुपतये नमः ओं माधवाय नमः ओं दोषवर्जिताय नमः ओं गोविन्दाय नमः ओं पुण्डरीकाक्षाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं त्रिलोकेशाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं पुंसे नमः ओं ऋषिकेशाय नमः ओं वासुदेवाय नमः ओं पद्मनाभाय नमः ओं महाप्रदाय नमः ओं दामोदराय नमः ओं चतुर्व्यूहाय नमः ओं पाञ्चाली मानरक्षणाय नमः ओं साल्वग्नाय नमः ओं स्मरस्लियागिने नमः ओं दन्तवक्रनिबर्हणाय नमः ओं दामोदरप्रियसखाय नमः ओं पृथुकास्वादनप्रियाय नमः ओं गृणिते नमः ओं दामोदराय नमः ओं श्रीदाय नमः ओं गोपी पुनरवेक्षकाय नमः ओं गोपिका मुक्तिदाय नमः ओं योगिने नमः ओं दुर्वासस्तृप्तिकारकाय नमः ओं अविज्ञातव्रजाकीर्ण पाण्डवालोकनाय नमः ओं जैने नमः ओं पार्थसारथ्यनिरताय नमः ओं प्राज्ञाय नमः ओं पाण्डवदूत्यकृते नमः ओं विदुरादित्यसन्तुष्टाय नमः ओं कुन्तीसन्तोषदायकाय नमः ओं सुयोधनतिरस्कर्त्रे नमः ओं दुर्योधन विखारविते नमः ओं विदुराभीष्टदाय नमः ओं नित्याय नमः ओं वाष्णेयाय नमः ओं मङ्गलात्मकाय नमः ओं पञ्चविंशति तत्तेशाय नमः ओं चतुर्विंशति देहपादे नमः ओं सर्वानुग्रहकायकाय नमः ओं सर्वदासार्घ सदार्चिताय नमः ओं अचिन्त्याय नमः ओं मधुरलाभाय नमः ओं साधुदर्शिने नमः ओं दुरासदाय नमः धनञ्जयाय नमः ओं श्यामगानप्रियाय नमः ओं धर्मदेनवे नमः ओं वर्णोत्तमाय नमः ओं अव्ययाय नमः ओं चतुर्युगक्रियाकर्त्रे नमः ओं विश्वरूपप्रदर्शकाय नमः ओं ब्रह्मबोधपरित्रात आर्ताय नमः ओं भीष्मार्थ चक्रप्रते नमः ओं अर्जुनायास विद्वंसिने नमः ओं कालदंष्ट्राविभूषणाय नमः ओं सुजातान नन्दमहिम्ने नमः ओं स्वप्नव्यापारित अर्जुनाय नमः ओं अकालसन्ध्याघटनाय नमः ओं चक्रान्तरितभास्कराय नमः ओं दुष्टप्रशमनाय नमः ओं पार्थप्रतिज्ञा परिपालकाय नमः ओं सिन्धुराजशिरःपादस्थानवक्त्रे नमः ओं विवेकदर्शे नमः ओं सुभद्राशोककर्णाय नमः ओं द्रोणोत्सोगादि विश्वताय नमः ओं पार्थमन्युनिराकर्त्रे नमः ओं पाण्डवोत्सवदाय नमः ओं अङ्गुष्ठाक्रान्तौक्कते कौन्देय रथचक्राय नमः ओं अहिशीर्षिने नमः ओं कालशोभप्रशमनाय नमः ओं भीमसेन जयप्रदाय नमः ओं अश्वत्थाम वदायास राधपाण्डुसत्वाय नमः ओं कृतिने नमः ओं विष्टिकास्त्रप्रशमनाय नमः ओं द्रौणी रक्षाविजर्शनाय नमः ओं पार्थापहारिताय नमः ओं द्रौणी चूडामणये नमः ओं अपङ्कुराय नमः ओं धृतराष्ट्रपरामृष्ट भीम प्रदिक् संस्तुताय नमः ओं भीष्मबुद्धिप्रदाय नमः ओं शान्ताय नमः ओं सरजन्त्रनिपादनाय नमः ओं गदाग्रजमन्मने नमः ओं पाञ्चाली प्रतिज्ञा परिपालकाय नमः ओं कान्तारी गोपकृत गुप्तधर्मसूनवे नमः ओं अनामयाय नमः ओं प्रपन्नार्तिवयच्छेत्रे नमः ओं भीष्मशल्य व्यपदायकाय नमः ओं शान्ताय नमः ओं शान्तनवोकीर्ण
सर्वधर्म समाहिताय नमः ओम स्वारित ब्रह्म विद्यार्थ परिवार्तकाय नमः ओम महास्त्रविदे नमः ओम प्रसाद प्रमोदाराय नमः ओम कांकेय सुख प्रतीताय नमः ओम विपक्ष पक्ष क्षयकृते नमः ओम परीक्षित प्राण रक्षणाय नमः ओम जगद्गुरवे नमः ओम धर्मसूनो वाचित्मते वाचिमे प्रवर्तकाय नमः विहितार्थकाय नमः ओम आप्तसत्काराय नमः ओम आसगात् परिवर्तकाय नमः ओम उत्तंग हर्षदाय नमः ओम आत्मीय दिव्य रूप प्रदर्शकाय नमः ओम जनकावगतस्कोक्त पारदाय नमः ओम सर्व पावनाय नमः अशोट यादवेत्रेकाय नमः ओम विगिताप्तादिपूतनाय नमः ओम समुद्रस्थापिताय नमः ओम आश्चर्य मुसलाय नमः ओम विष्णुवाहकाय नमः ओम मुनिशाबायुधाय नमः ओम पद्मासनादि त्रिदशार्थिताय नमः ओम सृष्टिप्रत्यवगात्काय नमः ओम स्वदामक मनोत्सुकाय नमः ओम प्रभासोलोकयुक्ताय नमः ओम नादामित निमित्तकृते नमः ओम सर्वयातव संसेव्याय नमः ओम सर्वोत्कृष्टपरिच्छदाय नमः ओम लोकालोकन संचारिणे नमः ओम वेलानिलघृत आश्रमाय नमः ओम कालात्मने नमः ओम यातवाय नमः ओम अनंताय नमः ओम सुधि संतुष्टमानसायकाय नमः ओम द्विजालोक लोकन संतुष्टाय नमः ओम पुण्यतीर्थ महोत्सवाय नमः ओम सत्काराक्लाक्ति अशेष ऊसुराय नमः ओम शुरवल्लभाय नमः ओम पुण्यतीर्थप्लुताय नमः ओम पुण्याय नमः ओम पुण्यदाय नमः ओम तीर्थभावनाय नमः ओम विप्रसात्कृत ओकेटाय नमः ओम शतकोटि सुवर्णदाय नमः ओम स्वमायामोहित अशेष वृष्टिवीराय नमः ओम विशेषविदे नमः ओम जलजायुध निर्देष्टे नमः ओम स्वात्मावेदित यादवाय नमः ओम देवताभीष्टवरदाय नमः ओम कृतकृत्याय नमः ओम प्रसन्नदये नमः ओम स्थिरतेषायुधबलाय नमः ओम सहस्रवाणि वीक्षणाय नमः ओम ब्रह्म वृक्षाच्छायासीनाय नमः ओम पद्मासनस्थिताय नमः ओम प्रत्यगात्मने नमः ओम स्वभावार्थाय नमः ओम प्रणीदानपरायणाय नमः ओम व्यादेषु वित्तपूज्यांग्रये नमः ओम निषाद भयमोचनाय नमः ओम पुलिन्दस्तुति संतुष्टाय नमः ओम पुलिन्दसुगतिप्रदाय नमः ओम दारुकार्पितपात्रादिकरणी योग्यते नमः ओम नीचित्रे नमः ओम दिव्यदुन्दुभि संयुक्ताय नमः ओम पुष्पवृष्टिप्रभूजिताय नमः ओम पुराणाय नमः ओम परमेशानाय नमः ओम पूर्णभूम्ने नमः ओम परिष्टुताय नमः ओम आद्यपते नमः ओम परस्मै ब्रह्मणे नमः ओम परमात्मने नमः ओम परात्पराय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम श्री रुक्मिणी सत्यभामा समेत श्री कृष्णाय परस्मै ब्रह्मणे नमः।
लक्ष्मीं क्षीरसमुद्धराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्गुरां श्रीमन्मन्तकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। ओम श्री नमः ओम दुर्गे नमः ओम पवित्री नमः ओम प्रमोदायञ्जे नमः ओम पौष्णे नमः ओम चोन्ने नमः मक्ष्ये नमः ओम देव्ये नमः ओम नित्यागदायै नमः ओम अनन्तनित्यायै नमः ओम नन्दिल्ये नमः ओम जनरञ्जन्यै नमः ओम नित्यप्रकाशिन्यै नमः ओम स्वप्रकाशस्वरूपिण्यै नमः ओम महालक्ष्म्यै नमः ओम महाकाल्यै नमः ओम महाकन्यायै नमः ओम सरस्वत्यै नमः ओम भोगवैभवसन्धात्र्यै नमः ओम भक्तानुग्रहकारिण्यै नमः ओम ईशावास्यायै नमः ओम महामायायै नमः ओम महादेव्यै नमः ओम महेश्वर्यै नमः ओम हृलेकायै नमः ओम परमायै नमः ओम शक्ति नमः ओम मातृका बीजरूपिण्यै नमः ओम नित्यानन्दायै नमः ओम नित्यबोधायै नमः ओम नान्दल्यै नमः ओम जनमोहिन्यै नमः ओम सत्यप्रदायन्यै नमः ओम सुप्रकाशात्मस्वरूपिण्यै नमः ओम त्रिपुरायै नमः भैरव्यै नमः ओम विद्यायै नमः हंसायै नमः वागीश्वर्यै नमः ओम शिवायै नमः ओम वाग्देव्यै नमः ओम महारात्रै नमः ओम कालरात्रै नमः ओम त्रिलोचनायै नमः ओम भद्रकाल्यै नमः ओम कराळ्यै नमः ओम महाकाल्यै नमः ओम तिलोत्तमायै नमः ओम काल्यै नमः ओम कराळवक्त्रान्तायै नमः ओम कामाक्षै नमः ओम कामदायै नमः ओम शुभायै नमः ओम चण्डिकायै नमः ओम चण्डरूपेशायै नमः ओम चामुण्डायै नमः ओम चक्रधारण्यै नमः ओम त्रैलोक्यजनन्यै नमः ओम देव्यै नमः ओम त्रैलोक्यविजयोत्तमायै नमः ओम सिद्धलक्ष्मी नमः ओम क्रियालक्ष्मी नमः ओम मोक्षलक्ष्मी नमः ओम प्रसादिन्यै नमः ओम उमायै नमः ओम भगवद्यै नमः ओम दुर्गायै नमः ओम शान्त्रै नमः ओम दाक्षायण्यै नमः ओम शिवायै नमः ओम प्रत्यङ्गराजै नमः ओम धराजै नमः ओम बेलाजै नमः ओम लोकमात्रे नमः ओम हरिप्रियाजै नमः ओम पार्वत्यै नमः ओम परमाजै नमः ओम देव्यै नमः ओम ब्रह्मविद्याप्रदायिन्यै नमः ओम अरूपाजै नमः ओम बहुरूपाजै नमः ओम विरूपाजै नमः ओम विश्वरूपिण्यै नमः ओम पंचभूतात्मिकाजै नमः ओम वाण्यै नमः ओम पंचभूतात्मिकाजै नमः ओम पराजै नमः ओम कालिन्यै नमः ओम वज्जिकाजै नमः ओम वाक्म्यै नमः ओम हविषे नमः ओम प्रत्यतिदेवताजै नमः ओम देवमात्रे नमः ओम सुरेशानाजै नमः ओम वेदगर्भाजै नमः ओम अंबिकाजै नमः ओम धृतगे नमः ओम संख्याजै नमः ओम जातगे नमः ओम क्रियाशक्ति नमः ओम प्रकृत्यै नमः ओम मोहिन्यै नमः ओम मख्यै नमः ओम यज्ञविद्याजै नमः ओम महाविद्याजै नमः ओम गुह्यविद्याजै नमः ओम विभावर्यै नमः ओम ज्योतिष्मद्यै नमः ओम महामात्रे नमः ओम सर्वमन्त्रफलप्रदायै नमः ओम दारिद्र्यध्वंसिन्यै नमः ओम देव्यै नमः ओम हृदयग्रन्थिभेदिन्यै नमः ओम सहस्रादित्यसङ्काशायै नमः ओम चन्द्रिकायै नमः ओम चन्द्ररूपायै नमः ओम गायत्र्यै नमः ओम सोमसम्भूत्यै नमः ओम सावित्र्यै नमः ओम प्राणमात्मिकायै नमः ओम शाङ्कर्यै नमः ओम वैष्णव्यै नमः ओम ब्राह्मण्यै नमः ओम सर्वदेवनमस्कृतायै नमः ओम सेव्यदुर्गायै नमः ओम कुबेराक्ष्यायै नमः ओम करवीरनिवासिन्यै नमः ओम जियायै नमः ओम विजयायै नमः जयन्तायै नमः अपराजितायै नमः गुब्जिकायै नमः कालिकायै नमः शास्त्रे नमः ओम बीनापुस्तकधारण्यै नमः सर्वज्ञहक्तये नमः ओम श्रीशक्त्यै नमः ओम ब्रह्मविष्णु शिवात्मिकायै नमः ईटापिङ्गलिका मध्यमृणालदन्तरूपिण्यै नमः ओम यज्ञशान्त्यै नमः प्रदायै नमः दीक्षायै नमः दक्षिणायै नमः सर्वयोगिन्यै नमः ओम अष्टाङ्गयोगिन्यै नमः देव्यै नमः निर्बीजध्यानघोषणायै नमः सर्वतीर्थस्थितायै नमः शुद्धायै नमः सर्वपर्वतवासिन्यै नमः वेदशास्त्रप्रमाणायै नमः देव्यै नमः ओम षटङ्गादिपदक्रमायै नमः शिवायै नमः दात्रे नमः शुभानन्दायै नमः ज्ञानस्वरूपिण्यै नमः वरदन्यै नमः मेनकायै नमः देव्यै नमः ब्रह्माण्यै नमः ब्रह्मचारिण्यै नमः एकाक्षरपरायै नमः दारायै नमः
भावबन्ध विनाशिन्यै नमः विश्वम्भराजै नमः धराधराजै नमः निराधाराजै नमः ओम अधिकस्वराजै नमः रागाजै नमः भुक्याजै नमः मावास्याजै नमः पूर्णिमाजै नमः हनुमत्यै नमः धृतये नमः शनिवाल्याजै नमः शिवाजै नमः भस्याजै नमः वैश्वदेव्यै नमः विशङ्किलाजै नमः विबलाजै नमः विशालाक्ष्यै नमः रक्षोज्ञै नमः सृष्टिकारण्यै नमः दुष्टविद्राविन्यै नमः देव्यै नमः सर्वोपद्रवनाशिन्यै नमः ओम शारदाजै नमः शरन्धानाजै नमः सर्वशास्त्रस्वरूपिण्यै नमः युद्धमध्यस्थिताजै नमः देव्यै नमः सर्वभूतप्रपञ्चनाजै नमः युक्ताजै नमः क्रूपाजै नमः शान्त्यै नमः शान्तिस्वरूपिण्यै नमः गङ्गाजै नमः सरस्वत्यै नमः वेण्याजै नमः यमुनाजै नर्मदाजै नमः आपगाजै नमः समुद्रवचनावासाजै नमः ब्रह्माण्डश्रोणिमेघलाजै नमः पञ्चवक्त्राजै नमः ओम दशभुजाजै नमः शुद्धस्फटिकसन्निभाजै नमः रक्ताजै नमः कृष्णाजै नमः सीताजै नमः भीताजै नमः सर्ववर्णाजै नमः नीरीश्वर्यै नमः कालिकाजै नमः ओम चक्रिकाजै नमः ओम देव्यै नमः ओम सद्याजै नमः वडुघाजै नमः सिताजै नमः धरुण्यै नमः नाद्यै नमः ज्येष्ठादेव्यै नमः सुरेश्वर्यै नमः विश्वम्भराजै नमः ओम धराजै नमः ओम गद्यै नमः कलाकविभञ्जन्यै नमः सद्याजै नमः रात्र्यै नमः ओम दिवे नमः ज्योत्सनाजै नमः गलाजै नमः गाष्टाजै नमः निमेक्षिकाजै नमः उड्यै नमः ओम गाद्याजन्यै नमः शुभ्राजै नमः संसारनमधारिण्यै नमः कपिलाजै नमः ओम कीलिकाजै नमः ओम अशोगाजै नमः मल्लिकानपमालिकाजै नमः ओम देव्यै नमः ओम नन्दिकाजै नमः शान्ताजै नमः वज्जिकाजै नमः भयवज्जिकाजै नमः कौशिक्यै नमः वैदिक्यै नमः देव्यै नमः ओम सौर्यै नमः रूपादिकाजै नमः अधिपाजै नमः दिग्वस्त्राजै नमः विवस्त्राजै नमः अन्निकाजै नमः कमलोद्भवाजै नमः श्री नमः सौम्यलक्षणाजै नमः ओम अथीतदुर्गाजै नमः सूत्रप्रबोधिन्यै नमः श्रद्धाजै नमः मेधाजै नमः कृते नमः प्रबलजनाजै नमः धारणाजै नमः कालजै नमः श्रुतये नमः स्मृतये नमः धृतये नमः ओम धन्याजै नमः इष्ट्यै नमः वागीशन्यै नमः विरक्ताजै नमः व्यापिन्यै नमः मायाजै नमः सर्वमाया प्रबलयै नमः महेन्द्रण्यै नमः मन्द्रण्यै नमः सिंही नमः इन्द्रजालस्वरूपिण्यै नमः अवस्थात्रय निर्मुक्ताजै नमः गुणत्रय विवर्जिताजै नमः ईशानत्रय निर्मुक्ताजै नमः सर्वरोग विवर्जिताजै नमः ओम योगिज्ञानान्दगम्याजै नमः योगज्ञानपरानाजै नमः त्रयीशिकाभेदज्ञानाजै वेदान्तज्ञानरूपिण्यै नमः ओम भारत्यै नमः कमलाजै नमः भाषाजै नमः पद्माजै नमः पद्मावत्यै नमः कृते नमः गौतम्यै नमः ओम गोमत्यै नमः गौर्यै नमः ओम ईशानाजै नमः हंसवाहिन्यै नमः नारायण्यै नमः प्रपादाराजै नमः झाण्डव्यै नमः ओम शंकरात्मजाजै नमः चित्रकण्ठाजै नमः सुदन्नाजै नमः श्री नमः माणव्यै नमः ओम मनुसंभवाजै नमः स्तंभिन्यै नमः क्षोभिन्यै नमः माद्यै नमः प्रभान्यै नमः चतुर्मारण्यै नमः मोहिन्यै नमः द्वेषण्यै नमः ओम वीराजै नमः घोरायै नमः द्रूपिन्यै नमः रुद्रैकदर्शिताजै नमः पुण्याजै नमः कञ्जान्यै नमः लाभकारण्यै नमः देवदुर्गाजै नमः ओम महादुर्गाजै नमः स्वप्नदुर्गाजै नमः अष्टभैरव्यै नमः सूर्यचन्द्राग्निरूपाजै नमः ओम गृहनक्षत्ररूपिण्यै नमः ओम बिन्दुनाथकलादीधाजै नमः ओम बिन्दुनाथकलात्मिकाजै नमः ओम दशवायुजयागाराजै नमः ओम कलाषोडसंयुक्ताजै नमः ओम काश्यभ्यै नमः ओम कमलाजै नमः ओम देव्यै नमः ओम नादचक्रनिवासिन्यै नमः ओम मृठाधाराजै नमः स्थिराजै नमः गुह्याजै नमः ओम देविकाजै नमः ओम चक्ररूपिण्यै नमः ओम अविद्याजै नमः ओम साध्वी नमः बुद्ध्याजै नमः ओम जम्बासुरनिपरकलाजै नमः शुभ्राजै नमः ओम कर्मनिर्मूलकारिण्यै नमः आदिलक्ष्मी नमः ओम गुणाधाराजै नमः पंचब्रह्मात्मिकाजै नमः पराजै नमः स्मृतये नमः ब्रह्मभुगवासये नमः सर्वसम्पत्तिरूपिण्यै नमः मृतसञ्जीविन्यै नमः मैत्र्यै नमः कामिन्यै नमः कामवर्जिताजै नमः निर्वाणमार्गदाजै नमः देव्यै नमः हंसन्यै नमः गाजिकाजै नमः क्षमाजै नमः सुपर्णाजै नमः गुणिन्यै नमः भिन्नगाजै नमः निर्गुणाजै नमः अखण्डिताजै नमः शुभाजै नमः स्वामिन्यै नमः वेदन्यै नमः ओम सख्यै नमः सागम्बर्यै नमः चक्रधारण्यै नमः ओम दण्डिन्यै नमः मुण्डिन्यै नमः व्याकर्यै नमः शिखिन्यै नमः सोमसम्भेदवे नमः ओम चिन्तामणये नमः सिद्धानन्दाजै नमः पंचबाणप्रबोधिन्यै नमः बाणश्रेणाजै नमः ओम सहस्राक्षाजै नमः सहस्रभुजपादुकाजै नमः ओम सन्ध्यावलगे नमः ओम त्रिसक्नन्द्याज्ञाजै ब्रह्माण्डमणिशोभूषणाजै नमः वासव्यै नमः वारुणी सेवनाजै नमः ओम कुलिकाजै नमः मन्त्ररञ्जिन्यै नमः जितप्राणस्वरूपिण्यै नमः कान्ताजै नमः काम्यवरप्रदाजै नमः मन्त्रब्रह्माण्डविद्यार्थाजै नमः ओम नादरूपाजै नमः अविश्वद्यै नमः अथर्वणीश्रुतये नमः शून्याजै नमः
कल्पनावर्जिताय नमः सत्याय नमः सत्याजातवे नमः ब्रह्माणाय नमः अमेयाय नमः अप्रवृद्धाय नमः प्राणदाय नमः गदगे नमः ओम अवर्णाय नमः पंचवर्णाय नमः सर्वदाय नमः ओम भुवनेश्वर्यै नमः त्रैलोक्यमोहिन्यै नमः विद्याय नमः सर्वभरदाय क्षराय नमः अक्षराय नमः ओम हिरण्यवर्णाय नमः हिरण्ये नमः सर्वोपद्रवनाशिन्ये नमः कैवल्यपदवीरेखाय नमः सूर्यमण्डलसंस्थिताय नमः सोममण्डलमध्यस्थाय नमः ओम मण्यमण्डलसंस्थिताय नमः ओम वायुमण्डलमध्यस्थाय नमः ओम व्यामोमण्डलसंस्थिताय नमः ओम चक्रिकाय नमः ओम चक्रमध्यस्थिताय नमः ओम चक्रमार्गप्रवर्धिन्यै नमः ओम गोकीलाकुलचक्राय नमः ओम वृक्षदाय नमः मङ्क्तिभावनाय नमः सर्वसिद्धान्तमार्गस्थिताय नमः षट्वर्णाय नमः वर्णवर्जिताय नमः रुद्धरुद्रहाराय नमः हल्द्री नमः सर्वसंहारकारिण्ये नमः पुरुषाय नमः पौरुषाय नमः दुष्टे नमः सर्वतन्त्रप्रसूदिकाय नमः अर्धनारीश्वर्यै नमः देव्यै नमः ओम सर्वविद्याप्रदायिन्यै नमः भार्गव्यै नमः जायुषी विद्यायै नमः ओम सर्वोपनिषत्तायै नमः व्यामोघोषणायै नमः अखिलप्राणायै नमः पंचकोशविलक्षणायै नमः ओम पंचकोशात्मिकायै नमः प्रतीशे नमः पंचब्रह्मात्मिकायै नमः शिवायै नमः जगज्जराजनद्री नमः पंचकर्मप्रसूदिकायै नमः ओम वाग्देव्यै नमः अपर्णाकारायै नमः सर्वकाम्यस्थितायै नमः स्थितये नमः अष्टादश चतुष्षष्टिपीठिकायै नमः विद्यायुधायै नमः कालिकायै नमः गर्हिण्यै नमः ओम व्यामायै नमः यक्षिण्यै नमः किन्नरेश्वर्यै नमः गेदज्ञै नमः मल्लिकायै नमः अशोकायै नमः वाराख्यै नमः धरण्यै नमः ध्रुवायै नमः नारसिंही नमः महाग्राजाय नमः भक्तानामार्तिनाशिकाय नमः अंतर्बलाय नमः स्थिराय नमः लक्ष्मी नमः जरामरणनाशिन्यै नमः श्रीरञ्जिताय नमः महामायाय नमः सोमसूर्याग्निलोचनाय नमः अधीतये नमः देवपात्रे नमः ओम अष्टपुत्राय नमः अष्टयोगिन्यै नमः अष्टप्रकृत्यै नमः अष्टाष्टविभ्रादिद्विकृताकृते नमः दुर्भिक्षध्वंसिन्यै नमः देव्यै नमः सीतायै नमः ओम संध्यायै नमः रुक्मिण्यै नमः ज्ञातिजायै नमः भार्गव्यै नमः देव्यै नमः देवजोनगे नमः तपस्विन्यै नमः ओम साकंवर्ये नमः महाशोनाय नमः ओम गरुडोपरि संस्थिताय नमः सिंहगाय नमः व्याघ्राय नमः देव्यै नमः ओम वायुगाय नमः महात्रिगाय नमः अकारान्तिक्षकारान्तगाय नमः सर्वविद्यादिदेवताय नमः ओम मंत्रव्याज्ञान निपुणाय नमः ज्योतिषास्त्रैकलोचनाय नमः इटा पिंगलिका मध्यशुषुम्नाय नमः ओम ग्रंथिभेदन्यै नमः गाढचक्राश्वभेदाय नमः गाढचक्रस्वरूपिण्यै नमः वैशारद्यै नमः मदिश्रेष्ठाय नमः वरिष्ठाय नमः सर्वदेविकाय नमः वैनाजज्ञै नमः वरारोगाय नमः श्रोणिवेलाय नमः भगीर्वलगे नमः जम्बिन्यै नमः जिम्बिन्यै नमः जिम्बकारिण्यै नमः गणकारिकाय नमः सारज्ञै नमः शक्तिकाय नमः अनन्ताय नमः सर्वव्याधिचिकिल्यै नमः देव्यै नमः देवशङ्कासाराय नमः वारितये नमः करुणाकराय नमः सर्वज्ञै नमः सर्वसम्पन्नाय नमः सर्वपापप्रभञ्जिन्यै नमः एकमात्रे नमः द्विमात्राय नमः त्रिमात्राय नमः अपराजय नमः अर्थमात्राय नमः पराजय नमः ओम सूक्ष्माय नमः सूक्ष्मात्तपराजय नमः अपराजय नमः एकवीर्याय नमः विषयज्ञानाय नमः षड्यै नमः देव्यै नमः मनस्विन्यै नमः ओम निष्कर्मगाय नमः निष्कलालोलाय नमः ज्ञानकर्मादिगाय नमः अखुनाय नमः सबन्नान्दलोचाय नमः व्यामोगराय नमः ओम अनिविदाय नमः ओम गद्यपद्यात्मिकाय नमः वाण्यै नमः सर्वालङ्कारसंयुधाय नमः ओम साधुवन्तवनस्याय नमः सन्ध्योवलगे नमः घटिकालये नमः षट्कर्मिकाय नमः गट्कसागराय नमः सर्वकर्मविवर्जिताय नमः ओम आदित्यवर्णाय नमः अपर्णाय नमः कामिन्यै नमः ओम वररूपिण्यै नमः ब्रह्माण्यै नमः ब्रह्मचन्दाय नमः वेदवास्यै नमः ओम ईश्वर्यै नमः शिवाय नमः पुराणज्ञाय मीमांसधर्मशास्त्रापसृतये नमः ओम सत्यो वेदव्यै नमः ओम सत्वायै नमः हंसायै नमः विद्यादिदेवतायै नमः विश्वेश्वर्यै नमः जगद्राज्यै नमः विश्वनिर्माणकारिण्यै नमः वैदज्ञै नमः ओम वेदरूपाय नमः कालिकायै नमः कालरूपाय नमः नारायण्यै नमः महादेव्यै नमः सर्वतन्त्रप्रबद्धिन्यै नमः हिरण्यवर्णरूपाय नमः हिरण्यपदसंवादये नमः ओम कैवल्यपदाय नमः पुण्याय नमः कैवल्यज्ञानलक्षिताय नमः ब्रह्मसम्पत्तिरूपाय नमः ब्रह्मसम्पत्तिकारिण्यै नमः वारुण्यै नमः वरुणाद्राय नमः सर्वकर्मप्रबद्धिन्यै नमः एकाक्षरपराय नमः युक्ताय नमः सर्वधारिद्र्यवल्यै नमः पाशाङ्कुशात्मिकाय नमः दिव्याय नमः वीणाव्याज्ञाक्षसूत्रप्रदे नमः एकमूर्तके नमः त्रयीमूर्तके नमः मधुकैटभवक्षिण्यै नमः शाङ्क्याय नमः शाङ्क्यवद्यै नमः ज्वालायै नमः ज्वालन्त्याय नमः कामरूपायै नमः जाग्रत्यै नमः सर्वसम्पदगे नमः सूक्ष्मायै नमः स्वेष्टदायिन्यै नमः कपारण्यै नमः दंष्ट्रायै नमः ओम मृगटीकुटिलालनाय नमः सर्वावासाय नमः सुलभाय नमः प्रकृते नमः अष्टे नमः सकृज्ञे नमः
चन्दोगनप्रीतिकायै नमः कल्मष्यै नमः करुणात्मिकायै नमः सूक्ष्मध्यै नमः ॐ महाघोषायै नमः ॐ घट्कसर्मधरायै नमः अचनये नमः शिल्पचित्रैकविद्योदायै नमः ॐ सर्वतोभद्रासासन्यै नमः अचिन्त्यलक्षणायै नमः ॐ शूद्रभाष्यनिपन्नायै नमः सर्ववेदान्तसम्पदगे नमः सर्वशास्त्रार्थमातृकायै नमः अकारादिक्षकारान्तमात्रवर्णक्रस्थलायै नमः सर्वलक्ष्मी नमः सदानन्दायै नमः सारविद्यायै नमः सदाशिवायै नमः सर्वज्ञायै नमः सर्वशक्तगे नमः केशरीरूपकायै नमः उचितायै नमः अनिमादिगुणोपेतायै नमः परायै नमः काष्ठायै नमः परागतगे नमः हंसयुक्तविमानस्तायै नमः हंसारूढायै नमः शशिप्रभायै नमः भवन्यै नमः वासनाकृतगे नमः अग्रस्तिलायै नमः अखिलायै नमः अखिलायै नमः चन्द्रहेतवे नमः विचित्राङ्गायै नमः व्यामोङ्गाविनोदिन्यै नमः ॐ वर्षायै नमः वार्षिकायै नमः ऋग्यजुस्सामरूपिण्यै नमः महानद्यै नमः ॐ नथिपुण्यायै नमः अकन्यपुनगुणक्रियायै नमः समाधिकितलप्तायै नमः ॐ वर्धायै नमः शोधव्यै नमः सुप्रियायै नमः करुणायै नमः नामाक्षरपरायै नमः देव्यै नमः ॐ उपसर्गनकाञ्जितायै नमः ॐ निपादोकृतायै नमः ॐ जङ्गामातृकायै नमः मातृरूपिण्यै नमः माशीनायै नमः श्यामायै नमः दृष्टन्यै नमः रावणाकृतये नमः ॐ लक्ष्यलक्षणयोगाढ्यायै नमः तत्रुवानाकृतये नमः एकरूपायै नमः नैकरूपायै नमः ॐ तस्यै नमः इन्दुरूपायै नमः दगाकृतये नमः समासन्धिकायै नमः स्वारागारायै नमः स्वधागारायै नमः श्रीभद्राङ्गदन्दितायै नमः गम्भीरायै नमः गगनायै नमः गुह्यायै नमः ॐ भोगीलिङ्गाधारण्यै नमः शेषवासुकी संसेव्यायै नमः जबलायै नमः वरण्यै नमः कारुण्याकरसम्पद्यै नमः ॐ कीलिकृते नमः मन्त्रकीलिकायै नमः शक्तिबीजात्मिकायै नमः सर्वमन्त्रेष्टायै नमः माक्षकामण्यै नमः माग्नेयायै नमः पार्वत्यै नमः अभ्यायै नमः वासव्यै नमः व्यामोदरायै नमः सत्यज्ञानात्मिकायै नमः ॐ नन्दायै नमः ब्रह्मण्यै नमः ॐ ब्रह्मणे नमः सदानन्द्यै नमः अविद्यावासनायै नमः ॐ मायायै नमः प्रकृत्यै नमः सर्वमोहिन्यै नमः शक्त्यै नमः धारणाशक्तियोगिन्यै नमः ॐ चिदग्धायै नमः ॐ वक्त्रायै नमः अरुणायै नमः महामायायै नमः मरीचये नमः मदमर्दिन्यै नमः विराजय नमः स्वाहायै नमः स्वधायै नमः शुद्धायै नमः निरूपस्तये नमः ॐ सुभक्तिकायै नमः ॐ विद्यायै नमः नित्यानित्यस्वरूपिण्यै नमः वैराजमार्गसञ्चारायै नमः सर्वसद्बद्धदर्हिण्यै नमः ॐ जालन्द्रै नमः मृडान्यै नमः भवान्यै नमः भववज्जिकायै नमः त्रिकालज्ञानायै नमः ॐ नाथातीतायै नमः समृद्धायै नमः प्राज्ञायै नमः धात्रीरूपायै नमः त्रिपुष्करायै नमः पराजितायै नमः विदानञ्जायै नमः विशेषगुणक्रियायै नमः ॐ हिरण्यकेशिन्यै नमः हेमब्रह्मयोत्रविचक्षणायै नमः मधुजिह्वायै नमः मधुमद्यै नमः मधुरोदरायै नमः मदगे नमः माधव्यै नमः महाभागायै नमः मेघगम्भीर ईश्वरायै नमः ब्रह्मविष्णुमहेशादिज्ञानान्तविषयज्ञानायै नमः नाभोवन्नि शिखाकारायै नमः ललाटे चन्द्रसन्निभायै नमः भ्रूमध्ये भास्कराकारायै नमः हृदि सर्वतारकृतये नमः ॐ कृत्तिकादिपरण्यन्दनक्षेद्यायै नमः ॐ गृहविद्यात्मिकायै नमः ज्योतिषे नमः ज्योतिष्पद्ये नमः मधुजिह्वायै नमः ब्रह्माण्डगर्भिण्ये नमः भालायै नमः सप्तावरणवेदवदायै नमः कुमारकुशलोदयायै नमः बगलायै नमः ॐ शिवदूत्यायै नमः शिवात्मिकायै नमः मेरुविद्यान्तसंस्थितायै नमः काश्मीरपनिवासिवन्यै नमः योगनिद्रायै नमः महानिद्रायै नमः विदित्रायै नमः वाक्यास्त्रियायै नमः स्वर्णदायै नमः महागङ्गायै नमः पञ्चाज्ञायै नमः पञ्चहम्भेदवे नमः सुप्रजायै नमः सुवीरायै नमः सुभोषायै नमः सुपतये नमः ॐ शिवायै नमः दुर्गायै नमः ॐ रक्तबीजान्तायै नमः हतकन्दर्वीजिकायै नमः समुद्रव्यामो मध्यस्थायै नमः ॐ समबिन्दुसमाश्रयायै नमः सौभाग्यजीवितायै नमः शाराचारवेक्ते नमः ॐ भारत्यै नमः भरताश्रितायै नमः नादब्रह्ममयी विद्यायै नमः ज्ञानब्रह्ममयी परायै नमः ब्रह्मनाट्यायै निरुद्यायै नमः ब्रह्मकैवल्यसाधनायै नमः कालिकेयमहोदारम् वीर्यविक्रमरूपिण्यै नमः पटवाग्निशिखावक्त्रायै नमः महाकमलदर्पणायै नमः महाभूतायै नमः महादद्वायै नमः महाशारायै नमः महाकृतवे नमः पञ्चभूतमहोग्रासायै नमः सर्वब्रह्माणायै नमः सम्पद्यै नमः सर्वरोग
प्रकीर्तके नमः पंचभूतादि देवताजे नमः ब्रह्मांडस्तु बहिर्व्याप्ताजे नमः विष्णुवक्ष विभूषिण्ये नमः शांकर्ये नमः प्रभाजे नमः वरदुर्गाजे नमः हेममालाजे नमः शिखामालाजे नमः त्रयीशिखाजे नमः पंचमोक्षणाजे नमः व्याधुवंजनाजे नमः पुण्यश्लोक प्रपन्नाजे नमः सर्वान्तर्याविरूपण्ये नमः सामगान समाराध्याजे नमः जीवैकलोक जीवात्मने नमः दडिकोटि रसत्ये नमः दारुण्ये नमः हरिसुन्दर्ये नमः मीननेत्राजे नमः ओम इंद्राक्षे नमः विशालाक्षे नमः सुमंगलाजे नमः सर्वमंगलसंपन्नाजे नमः साक्षात् मंगलदेवताजे नमः दीप्ताजे नमः अर्थचंदलोदंष्ट्राजे नमः यज्ञवाटी विनाशिन्ये नमः महादुर्गाजे नमः महोत्साहाजे नमः रागिनीध्याजे नमः सागिनीध्याजे नमः समस्तविषये नमः षठाधारा देवताजे नमः भुवनज्ञानशेनाजे नमः भुवनाकारवल्लभाजे नमः शाश्वत्ये नमः शाश्वताकाराजे नमः लोकानुग्रहगामिन्ये नमः सारस्वे नमः मनस्विन्ये नमः हंसाजे नमः ओम हंसलोकप्रदायिन्ये नमः ओम चिन्मुद्रालङ्कृतकराजे नमः कोटिसूर्यसमप्रभाजे नमः ओम सुखप्राणिशिरोरेखाजे नमः ओम सददृष्टिप्रदायिन्ये नमः ओम सर्वसाङ्गाद्यदोषज्ञाजे नमः ओम गृहोपद्रवनाशिन्ये नमः ओम शुक्रजन्तुभयज्ञाजे नमः ओम भिक्षरोगार्तिपञ्जे नमः ओम सदाशान्ताजे नमः ओम सदाशुद्धाजे नमः ओम गृहचित्रनिवारिण्ये नमः ओम कलिदोषप्रवनाजे नमः ओम कोलाहलपुरस्थिताजे नमः ओम गौर्ये नमः ओम लाक्षिण्ये नमः ओम मुग्याजे नमः ओम मायाजे नमः ओम विद्याजे नमः ओम मूलभूताजे नमः ओम वासव्ये नमः ओम विष्णुचेतनाजे नमः ओम वादिन्ये नमः ओम अशुरूपाजे नमः ओम पशुरक्तपरिचिताजे नमः ओम शान्तस्ताजे नमः ओम चन्द्रहृदयाजे नमः ओम मन्त्रस्वजन्तभैरव्ये नमः ओम वनमालाजे नमः ओम वैजयन्त्यै नमः ओम पञ्चदिव्यायुधात्मिकाजे नमः ओम पीताम्बरव्ये नमः ओम सञ्जत्कौस्तुभाजे नमः ओम हरिकामिन्ये नमः ओम नित्याजे नमः ओम रमाजे नमः ओम रामाजे नमः ओम रमण्ये नमः ओम मृत्युपञ्जनाजे नमः ओम ज्येष्ठाजे नमः ओम काष्ठाजे नमः ओम धनिष्ठादाजे नमः ओम शारङ्गे नमः ओम निर्गुणप्रियाजे नमः ओम मैत्रेयाजे नमः ओम मित्रविद्याजे नमः ओम शैवशेषकलाशयाजे नमः ओम वारणाशिवारस्याजे नमः ओम तुभ्यं नमः ओम अंबाजे नमः ओम विष्णुसर्वासाजे नमः ओम महेश्वर्ये नमः ओम सर्वलोकजनन्ये नमः ओम पुण्यमूर्तये नमः ओम सिद्धलक्ष्मी नमः ओम महाकाल्ये नमः ओम महालक्ष्मी नमः ओम सत्योजातादि पंचाग्निरूपाजे नमः ओम पंचवज्रगाजे नमः ओम यन्त्रलक्ष्मी नमः ओम भवद्ये नमः ओम आदगे नमः ओम आद्यादगे नमः ओम दोषवर्जिताजे नमः ओम जगन्लक्ष्मी नमः ओम जगन्मात्रे नमः ओम विष्णुपत्न्ये नमः ओम नवकोटि महाशक्ति समुवास्य पदाम्बुजाजे नमः ओम कुणत् सौवर्णरत्नाढ्याजे नमः ओम सर्वाभरणभूषिताजे नमः ओम अनन्तनित्यमहिषिण्ये नमः ओम प्रपञ्चेश्वरनायक्ये नमः ओम अद्युच्छ्रितपदाद्याजे नमः ओम परमयोधनायक्ये नमः ओम नागपृष्ठधाराद्याजे नमः ओम विष्णुलोकविलासिन्ये नमः ओम वैकुण्ठराजमहिषिण्ये नमः ओम श्रीरङ्गनगराश्रिताजे नमः ओम रङ्गनायक्ये नमः ओम भूभूद्ये नमः ओम कृष्णाजे नमः ओम वरदवल्लभाजे नमः ओम कोटिब्रह्मादिसंसेव्याजे नमः ओम कोटिरुद्रादिकीर्तिदाजे नमः ओम मातुलङ्गवयं केटं बिभ्रद्यै नमः ओम सौवर्णषट्कं बिभ्रद्यै नमः ओम पद्मद्वयं ददानाजे नमः ओम पूर्णबिम्बं बिभ्रद्यै नमः ओम क्षीरं ददानाजे नमः ओम वरधावयेदानदायै नमः ओम पाशं बिभ्रद्यै नमः ओम अंकुशं बिभ्रद्यै नमः ओम शङ्खं वहन्त्यै नमः ओम चक्रं वहन्त्यै नमः ओम शूलं वहन्त्यै नमः ओम कृपाणिकां वहन्त्यै नमः ओम धनुर्बाणो बिभ्रद्यै नमः ओम अक्षमालां ददानाजे नमः ओम चिन्मुद्रां बिभ्रद्यै नमः ओम अष्टादशभुजाजे नमः ओम लक्ष्म्यै नमः ओम महाष्टादशपीठिकाजे नमः ओम भूमिनीलादिसंसेव्याजे नमः ओम स्वामी सिद्धानुवर्तिन्यै नमः ओम पद्माजे नमः ओम पद्मालयाजे नमः ओम पद्मन्यै नमः ओम पूर्णकुम्भाभिषेचिताजे नमः ओम इंदिराजे नमः ओम इंदिराभाष्याजे नमः
ஓம் க்ஷீரசாகர கன்யகாஜை நமः ஓம் பார்கவ்யை நமः ஓம் ஸ்வதந்திரேஷாஜை நமः ஓம் அசிகிருஹ ஜெகத்பதகே நமः ஓம் மங்களானாம் மங்களாஜை நமः ஓம் தேவதானாம் தேவதாஜை நமः ஓம் உத்தமானாம் உத்தமாஜை நமः ஓம் ஸ்ரேயசே நமः ஓம் பரமாமிருதாஜை நமः ஓம் தனதான்யாபிவிருத்தியே நமः ஓம் சார்வபௌம சுகோத்ஸ்ரகாஜை நமः ஓம் ஆந்தோலிகாதி சௌபாக்யாஜை நமः ஓம் மத்யேவாதி மகோதயாஜை நமः ஓம் புத்திரபௌத்ராபிவிருத்தியே நமः ஓம் வித்யாபோகபலாதிகாஜை நமः ஓம் ஆயுராரோக்கிய சம்பதகே நமः ஓம் அஷ்டைஸ்வர்யே நமः ஓம் பரமேஷ விபூதகே நமः ஓம் சூக்ஷ்மார்த்த சூக்ஷ்மதரகதகே நமः ஓம் அவ்யாஹத மகாபாக்யாஜை நமः ஓம் அக்ஷோபிய விக்ரமாஜை நமः ஓம் வேதானாம் சமன்வயாஜை நமः ஓம் வேதானாம் அபிரோதயாஜை நமः ஓம் நிஸ்ரேயசபதப்பிராப்தி சாதனாஜை நமः ஓம் பலாஜை நமः ஓம் ஸ்ரீமந்திர ராஜராஜ்ஞே நமः ஓம் ஸ்ரீவித்யாஜை நமः ஓம் க்ஷேமகாரண்யே நமः ஓம் ஸ்ரீம் பீஜவசந்துஷ்டாஜை நமः ஓம் ஐம் ஹ்ரீம் ஸ்ரீம் பீஜபாலிகாஜை நமः ஓம் பிரபத்திமார்கசுலபாஜை நமः ஓம் விஷ்ணோः பிரதமகிங்கர்யை நமः ஓம் க்ளிங்காராட்ட சவித்ரி நமः ஓம் சௌமங்கல்யாதிதேவதாஜை நமः ஓம் ஸ்ரீ ஷோடசாட்சரி வித்யாஜை நமः ஓம் ஸ்ரீயந்திரபுரவாசின்யை நமः ஓம் சர்வமங்கலமாங்கல்யாஜை நமः ஓம் சிவாஜை நமः ஓம் சர்வார்த்த சதகாஜை நமः ஓம் சரண்யாஜை நமः ஓம் திரையம்பகாஜை நமः ஓம் தேவ்யை நமः ஓம் நாராயண்யை நமः ஓம் பக்தா அனுகிரகப்பிரதாயின்யை நமः ஓம் மகாலக்ஷ்மியை நமோ நமः. Allah
Bhagavat
start the proceedings at 7:30 a.m. In Pooja to go, followed by Pooja to Asata. Then we will have the Navadvina Homa and Mahalakshmi Homa. And then followed by Pooja.